सीतापदे सीतापदे राम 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 राम। श्री रामनाम संकीर्तन की जय। जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम। हर हर नम पार्वती पदे हर हर महादेव। सिद्धि विनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सर्व साधुमंडल की जय। प्रहलाद नारद पराशर पुंडरीक व्यास अम्बरीश शौनक भीष्म दाल्प्यान् रुक्मांगद अर्जुन वशिष्ठ विभीषणादीन् पुण्यानिमान् परम भागवतान् स्मरामि। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। ஸ்ரீ பதியான சீதாராமுடைய பூர்ணடிகிற விசேஷத்தெல்லாம் நடந்து வரக்கூடிய இந்த பாகவத மூலப்பாராயணம் நம்ம மகாத்மியத்தோட பூர்த்தி பண்ணியிருக்கோம். பாகவதத்துல முதல் ஸ்கந்தத்திலிருந்து ஆரம்பிச்சிடலாம் பாராயணம். ஓம் தத் சத். ஓம் நமோ பகவதே வாசுதேவாய. श्रीमद् भागवत महापुराणं प्रथम स्कंध अद प्रथमोऽध्याय। जन्मात्यस्य यदो अन्वयात् यदरदश्च अर्थेषु अविज्ञस्वराट् तेने ब्रह्म हृदय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृतां यदा विनिमयः यत्र त्रिसर्गोऽमृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्म प्रोजित कैतवो अत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवम् अत्र वस्तु शिवदं तावत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परिरीश्वरः सत्यो हृदि अवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं सुगमुखाद अमृतद्रव संयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे अनिमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहर्ष सममासत दये गदादुमुनयः प्रादर्हुदहुदाग्नयः सत्कृतं सूदमासीनं भक्तच्छोयिदमादरात्। अप्रशोहिदमादरात् अप्रशोहिदमादरात् ऋषिवचुः त्वया खलु पुराणानि सेतिहासानि चानः आख्यातानि अप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावर विदो विदुः वेदतत्त्वं सौम्य तत्सर्वं तत्पदः तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यत्विनिश्चितं पुंसं यः अन्ततश्रेयः तन्न संसितमर्हसि प्रायेण अल्पायुष सप्य खलु वस्मिन् युकेचनः मंताः सुमन्तमधियो मंदवाक्या हि उपद्रुताः भूरिणि भूरि कर्माणि स्वदव्यानि विभागशः अधसाधु अत्र यत्सारं समुत्सृत्य मनीषयाम् ब्रूहिण शतदानानां येन आत्मा सम्प्रसीदति सूदजान्ठानासि पत्रं ते भगवान् सत्पदाम्पतिः देवक्यां वसुदेवस्य जादो यस्य चिकीर्षया तत्र शुश्रूषमाणानाम् अर्हसि अङ्ग अनुवर्णितं यस्य अवतारो भूतानां क्षेमाय च भवाय च आवर्ण संस्कृतिं घोरां यन्नाम विवश गृह्णन् तद सत्य विमुच्येते यद्विभेदि स्वयं भयं यत्पाद संशयं यत्पाद संशयाः सूद मुनय प्रशमायनाः सत्यः गुणन्ति उपस्पृष्टाः स्वदन्यावो अनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेत्यकर्मणः श्रुतिकामन शृणुयात् यश कलिमलापहं तस्य कर्माणि उदाराणि परिहितानि सूरिभिः ब्रूहिण शतदानानां ब्रूहिण शतदानानां लीलया तदतः कलाः अदाख्या हि हरे देमन् अवतार कथा शुभाः लीला विदधतः स्फैरम् ईश्वरस्य आत्ममायया वयं तु न वितृप्याम उत्तम श्लोक विक्रमे यच्छृण्वतं रसज्ञानं स्वादु स्वादु पदे पदे स्वादु स्वादु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अधिमत्यानि भगवान् गूढ कपटमानुषः कलिमाहतमाज्ञाय क्षेत्रस्मिन् वैष्णवे वयम् आसीन तीर्थसत्रेण कदायां सक्षणा हरेः त्वं न सन्दर्शितो तत्र दुस्तरं निस्तिदृश्यतां कलिं सत्त्वहरं पुंसां कर्णधार इवार्णवं ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां कष्टम् अधुनोपेते धर्मः कं शरणं गतः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने
प्रथम अध्याय श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय हर नम पार्वतीपति हर महादेवा सिद्धिविनायक स्वामी की जय आंजनेय स्वामी की जय सद्गुरु महाराज की जय सकल साधु मंडली की जय अद तृतीय अध्याय व्यास उवाच यदि संप्रश्न संहृष्टो विप्राणं रोमहर्षणिः प्रतिभुज वचस्तेषां प्रवक्तुम् उपचक्रमे सुदुवाच यं प्रव्रजन्तम् अनभेदकृत्यं त्वयि वायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवो विनेदुः तं सर्वभूतहृदयं मुनिम् आणतोऽस्मि यस्मानुभावम् अखिलश्रुतिसारम् एकम् अध्यात्मदीपम् अतिथिदृशदां तमोन्तं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुम् उपयामि गुरुमुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत् मुनयः साधुपृष्ठोऽहं भवद्भिर्लोकमङ्गलं यत्कदा कृष्ण संप्रश्नः येनात्मा सुप्रसीदति स वै पुंसां परो धर्मो यदा भक्तिरधोक्षजे अहैतुकी अप्रतिहता ययात्मा संप्रसीदति वासुदेवे भगवति भक्तियोः प्रयोजितः जनयत् आशु वैराग्यं ज्ञानं च यदहैतुकं धर्मस्वानुष्ठित पुंसां विश्वक्सेन कदासु यः न उत्पद्यते यद् श्रमयेव हि केवलं धर्मस्य हि आभवर्गस्य न अर्थो अर्थाय उपकल्पते न अर्थस्य धर्मकान्तस्य कामो लाभाय स्मृतः कामस्य न इन्द्रियप्रीतिर्लाभो जीवेत यावदा जीवस्य तत्त्वजिज्ञासा न अर्थो यश्च कर्मभिः वदन्ति तत्तत्त्वविदस्तत्त्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवान् इति शब्दते तत्सत्तदान मुनयः ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया अदपुंबित्वजश्रेष्ठ वर्णाश्रम विभागशः स्वनिष्ठितस्य धर्मस्य संसिद्धिर्हरिदोषणं तस्मात् एकेन मनसा भगवान् सत्पदां पदिः शोधव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यता यदनुत्यासना युक्तः कर्मक्रन्तिनिबन्धनं चिन्तन्ति कोविदस्तस्य कोण कुर्यात् कथारतिं शुश्रूषौ सत्तताणस्य वासुदेव कथारुचिः स्यान् महत्सेवया विप्राः पुण्यतीर्थनिषेवणान्ते शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः कृत्यन्तस्तु हि अपुत्राणि विदनोति सुहृत्सदाम् अष्टप्रायेषु अपुत्रेषु नित्यं भागवत सेवया भगवत्युत्तम श्लोके भक्तिर्भवति नैष्टिकी तदा रजस्तमो भावाः कामलोपातयश्चिये चेदयेदिरनावित्तं स्थितं सत्त्वे प्रसीदति एवं प्रसन्न मनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते भिद्यते हृदयक्रन्ति चित्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे अदो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवति कुर्वन्ति आत्मप्रसादिनीं सत्त्वं रजस्तम इति प्रकृतेर्गुणास्तिः युक्त परपुरुष एक इहास्य दत्ते स्थित्यादि हरिभिरिञ्चि हरेदि संज्ञाः श्रेयांसि तत्र खलु सत्त्वधनुर्नृणां स्युः पार्थिवादारुणो धूमस्तस्मात् अग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद् ब्रह्मदर्शनं बेजरे मुनयो अदाक्रे भगवन्तं अधोक्षजम् सत्त्वं विशुद्धं क्षेमाय कल्पन्ते ये अनुदानिह मुमुक्षवो घोररूपान् हित्वा भूतपतिनत नारायण कलाशान्त भजन्ति हि अनसूयवः रजस्तम प्रकृतयः समशीला भजन्ति वै पितृभूतप्रजयसादिन् श्रेयैश्वर्य प्रजप्सवः वासुदेव परा वेद वासुदेव परा मगाः वासुदेव परा योगः वासुदेव परा क्रियः वासुदेव परं ज्ञानं वासुदेव परं तपः वासुदेव परो धर्मो वासुदेव परा गतिः स ये वेदं ससज्जाक्रे भगवानात्ममायया सदसुत्रूपया चासो गुणमय्या गुणो विभुः दया बलसितेष्वेषु गुणेषु गुणवानिव अन्धप्रविष्ट आपादि विज्ञानेन विजृम्भितः यदा हि हविहितो वह्निः तारिष्वेक स्वयोनिषु नानेव बाधि विश्वात्मा बोधश्च तदा पुमान् असौ गुणमयैर्भाविः बोधसूक्ष्मेन्द्रियात्मभिः स्वनिर्मिदेषु निर्विष्टो भुङ्क्ते बोधेषु तद्गुणान् भावयत्येष सत्त्वेन लोहान् वै लोहभावनः लीलावतार अनुरुद्धः देवदिर्यं नरादिषु श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद अद तृतीय अध्यायः सुदुवाच भगवानुடைய அவதாரங்கள் सुदुवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्बोधं षोडशकलम् आदौ लोकस्य सुक्षया यस्यां भवस्य शयनस्य योगनिद्रां विदन्वदः नाभिहृदात् अम्बुजादासीत् ब्रह्म विश्वसुजाम्पतिः यस्य अवयव संस्थानिः कल्पितलोकविस्तरः तत्ते भगवतो रूपं विशुद्धं सत्त्वमूर्जितं
पश्यन्त्यतरूपम् अतप्रचक्षुषा सहस्रपादोर् भुजाननात्पदम् सहस्रमूत्र श्रवणाक्षिनासिकम् सहस्रमौल्यम्बरकुण्डलोलसत् एतन्नानावतारणम् इदानीं बीजमव्ययम् यस्य अंशेन सृज्यन्ते देवदिज्यं नरादयः स एव प्रथमं देवः कौमारं सद्गमास्थितः चचार दुश्चरं ब्रह्मचर्यमखण्डितं द्वितीयं तु भवायास्य रसादलकथामहिम् उत्तरिष्यन् उपादत्त यज्ञेश सौहरमपुः तृतीयं ऋषिसर्गं च देवऋषित्वमुपैत्य सः तन्द्रं सात्पदमाशिष्ट नैष्कर्म्यं कर्मणां यतः दुर्य धर्मकला सत्के नरनारायण ऋषि भूत्वा आत्मसमोपेतम् अकरोत् दुश्चरं तपः पञ्चम कपिलो नाम सित्तेश कालविप्लुतं प्रोवाच आसुरीये सांख्यं तत्त्वक्राम विनिर्णयं षष्ठे अत्रि अपत्यत्वं प्रदः प्राप्तो अनसूयया आन्वीक्षिकीम् अलर्काय प्रहादिप्य ऊचिवान् तद शब्दमा आहुत्यां रुचिर्यज्ञम् अप्यजायत स यामत्यैः सुरगणैः अभवत् स्वायम्भुवान्तरम् अष्टमे मेरुदेव्यां तु नाभिर्जात उरुक्रमः दर्शयन् पद्मतीराणम् ऋषिभिर्याचितो बेचे नवमं पार्थिवं बभुः दुक्तेमं ओषधिर्विप्राः दुक्तेमं ओषधिर्विप्राः तेनायं स वषत्तमः रूपं स जगृहे मात्स्यं चक्षुषोत् अधिसंप्लवे नाभ्यारोप्य महिमय्याम् अपत् वैवस्पदं मनुं सुरासुराणां उदितिं मत्तदाम् अन्तराचलं तत्र कमलरूपेण पृष्ठ एकादशे विभुः दान्वन्तरं द्वादशमं त्रयोदशमं एव च अवायत् सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशं नारसिंहं विप्रत्यैतेन्द्रमूर्जितं तदारकरजे वक्षः येरहं कडकृत्यता पञ्चदशं वामनकं कृत्वा आघात अत्वरं बलेः पदत्रयं याचमानः प्रत्यादित्य सुस्त्रिविष्टभम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिशब्द कृत्वा कुपितो नक्षत्राम् अहरोन्महिं तदशब्ददशजातः सत्यवत्यां पराशरात् चक्रे वेदधरो शाखा दृष्ट्वा पुंस अल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्यान् यतः परम् एकोनविंशतिमे पृष्ठशु प्राप्य जन्मनि रामकृष्णौ यदि भुवो भगवान् अहरत्परम् तद् खलु सम्प्रवृत्ते सम्मोहे सुरत्विषां बुद्धो नाम्ना अजनसुतः कीकरेषु भविष्यति अदासु सुख युवसन्ध्यायां दस्यु प्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्गिर्जगत्पतिः अवतार हि असंख्येया हरे सत्परिते त्विजाः यदा विदासिनः कुल्याः सरसस्युः सहर्षशः ऋषयो मणवो देव मनुपुत्र महोजसः कला सर्वे हरेरेव सप्रजापतयस्तदा येदेच अंशकला पुंसः कृष्णस्तु भगवान् स्वयं इंद्रादि व्याहरं लोकं मृडयन्ति युगे युगे जन्मगुह्यं गो भगवतो यद प्रयदो नरः सायं प्रादुर्गृणन् भक्त्या दुःखक्रामत् विमुच्यते एतत्रोपं भगवतो ह्यरूपस्य चितात्मनः मायाकोणैर्विरचितं महदादिपितात्मनि यदा नवसि मे गो रेणर्वा पार्थिवानिले एवं दृष्टत्वम् आरोपितम् अबुद्धिभिः अबुद्धिभिः यदा नभसि मे गो रेणिर्वा पार्थिवानिले एवं दृष्टत्वम् आरोपितम् अबुद्धिभिः अदपरं यदव्यक्तम् अव्यूढ गुणव्यूहितम् अतृष्टश्रुतवस्तुत्वात् जीवो यत्पुनर्भवः यत्रेम सदृत्रूपे प्रतिषिद्धे स्वसंविदा अविद्यया आत्मनि कृते इति तद्ब्रह्मदर्शनम् नित्यशोभरदा देवी माया वैशरतिमतिः सम्पन्न एवेदि मधुः महिं निस्पे महीयते एवं जन्मानि कर्माणि ह्यकर्तुर अजनस्य च वर्णयन्ति स्म कवयो वेदमुख्यानि हृत्पदेः सभा इदम विश्वम् अमोघलीलः सृजत्यवतर्ति न सज्जते अस्मिन् बोधेश च अन्तर्हितः आत्मतन्त्रः षड्वर्गं जिक्रति षड्गुणे सह न चास्य कश्चिन् निपुणेन तादुः अवेदि जन्तुः कुमनीष ऊदिः नामानि रूपाणि मनोवचभिः सन्दन्वदो नरसृज्यां विभाज्ञः सवेद धातुः पतिभिं परस्य दुरन्तवीर्यस्य रदाङ्गपाणेः यो अमाय्या सन्तुदयानुवृत्त्या
भजेति तत्पाद सरोजकन्तम् अदेहदन्य भगवन्त यत्तं यत्वासुदेवे अखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूयः परिवर्त उग्रः। इदं भागवतं नाम पुराण ब्रह्म संहितम् उत्तम श्लोकचरितं चकार भगवान् ऋषिः निश्रेयसाय लोकस्य धन्यं स्वस्तेन महत् तदिदं ग्राहयामास सुदम् आत्मवदाम्बरं सर्ववेदेतिहासानां सारं सारं समुद्रदं सदु संश्रावयामास महाराजं परीक्षितं प्रायोपविष्टं गंगायां परितं परमर्षिभिः कृष्णेस्पदामुपगते धर्मज्ञानाद्भिः सह खलु नष्टदृशां येष पुराणार्को अधुनोदितः तत्र कीर्तयदो विप्राविप्रेषिर्भूरितेजसः अहं चात्यगमं तत्र निविष्ट सदनुग्रहात् सोहम श्रावयिष्यामि यथातीतं यथामति। श्री हरे नमः श्री हरे नमः श्री हरे नमः। गोपिका जीवन स्मरण गोविंद गोविंद। अथ चतुर्थोऽध्यायः। व्यासोवाच इति ब्रुवाणं सस्तूय मुनीनां तीर्थसत्रिणां वृत्तकुलपतिः सूदं वक्रच शौणुः प्रवृत्त शौणुवाच सूद सूद महाभाग अतनो वदतां वर कदां बाहवतीं पुण्यां यदाह भगवान् सुगः कस्मिन् जिहे प्रवृत्तेयं स्थाने वा केन हेतुना कुद संजोदित कृष्णः कृतवान् संविदा मुनिः तस्य पुत्र महायोगी समत्र निर्विकल्पकः एकान्तमतिरुन्नक्तो ऊढो मोडे यवेयते दुष्पाणयान्तं ऋषिमात्मजम् अप्यनग्नं देव्य हर्य परिदुर्न सुतस्य चित्रं तत्वीक्ष्य पृच्छति मुनौ जगतस्तवास्ति स्त्री पुंबिदानत सुतस्य विविक्त दृष्टेः कथमालक्षित पौरैः सम्प्राप्त गुरुचाङ्गलान् उन्मत्तमोह जडवत् विचरन् गजसाह्वये कथं वा पाण्डवे यस्य राजऋषिर्मुनिना सह संवाद संवोत्ताद यत्रैषा सात्वती श्रुतिः स गोदोहन मात्रं हि गृहेषु गृहमेदिन अपेक्षिते महाभागः तीर्थिकुलं तदाश्रमम् अभिमन्युसुतं सूद प्राहुर्बाहुदत्तमं तस्य जन्म महाश्चर्यं कर्माणि च गृणीहिनः स सम्राट् कस्य वा हेतोः पाण्डुना मानवर्तनः प्रायोपविष्टौ गङ्गायाम् अनतृत्य अधिराश्रियं नमन्ति यत्पादनिषेधमात्मनः शिवाय हानीये धनानि शत्रवः कथं स वीरश्रियमङ्गदस्थितं इवैषदुत्सृष्टमहो सखासुभिः शिवाय हानि शिवाय लोकस्य भवाय बोधये य उत्तम श्लोक परायणा जनः जीवन्ति नात्मात्मसौ पराश्रयं मुमोच निर्वित्य कुदकलेवरं तत्सर्वं न समाचक्ष्व पृष्टो यदि किञ्चन मन्यत्वं विषये वाचां स्नादमन्यत्र चान्तसात् सुदोवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातपराशरात्योगी वासव्यां कलया हरिः स कदाचित् सरस्वत्याम् उपस्पृश्य जलं शुचि विविक्तदेश आसीन उदितेरभिमण्डले परावरज्ञसऋषिः कालेन अव्यक्तरंहसा युगधर्म व्यधिकरम प्राप्तं भुवि युगे युगे बौद्धिकाणां च भावानां शक्तिहासं च तत्कृतम् अश्वत्थानां निस्वत्वान् दुर्मेधं हसितायुषः दुर्भगं च जनान् भिक्ष मुनि दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यत्तत्यो हितममोहदृक् चातुर्होत्रं कर्म सुत्तं प्रजानां भिक्ष वैदिकं वेदात्यज्ञ सन्त्यज्य वेदमेकं चतुर्विधं ऋक्यज साम अथर्वाक्य वेद चत्वार ऋतुदाः इतिहास पुराणं च पंचम वेद उच्यते तत्रक् वेदतर पैलः सामको जैमिनि कविः वैशम्पायन एवैको निष्णातो यजुषामुद अथर्वाङ्गिरसम् आसीत् सुमन्तुर्दारुणो मुनिः इतिहास पुराणानां पिता मे रोमहर्षणः दयेद ऋषयो वेद स्वं स्वं व्यस्य अनेकदाः शिष्य प्रशिष्य तच्छिष्यैः वेदास्ते शाखिनो भवन् दयेव वेद दुर्मेधहि दार्यन्ते पुरुषर्यदा एवं सकार भगवान् व्यासः कृपणवत्सलः श्रीसूत्रत्वजवन्तूनां त्रयीन श्रुतिगोचर कर्मशयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसि त्वजः सर्वात्मकेनापि यदा नादृश्यतृतीयं ततः नादिप्रसीदतृतीयः सरस्वत्यास्तटे शुचौ वितर्कयन् विपिक्तस्त इदं प्रोवाच धर्मवित् धृतवृतेन हि मया चन्दांसि गुरवो अग्नयः माणिदा निर्बलीगेन गृहीतं चानुशासनं भारत व्यपदेशन हि आम्नायार्थश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीसूत्रादिभिरप्युत तदा विपदमे दह्यो ह्यात्मा चैवात्मना विभुः असम्पन्न इवाबादि ब्रह्मवर्चस्य सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रिया परमहंसानां न प्रियाः परमहंसानां दयेव ह्यच्युतप्रियः तस्य वेङ्कलमात्मानं मन्यमानस्य कित्यतः कृष्णस्य नारदो अप्यगात् आश्रमं प्राक् उदाहृतं तम अभिज्ञाय सहसा प्रत्युत्थायाहदं मुनिः पूजयामास विधिवत् नारदं सुरपूजितम्। श्री हरे नमः शर्म नमः। गोपिका जीवन स्मरण गोविंद गोविंद। अथ पंचमाध्यायः। सुदुवाच अदतं सुगमासीन उपासीनं बृहश्रवाः
देवर्षि प्राह तत्षि वीणावाणि स्मयन्निव नारदवाच आराश्चर्य महाभाग भवद कश्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा जिज्ञासितं सुसम्पन्नम् अभिधे महतत्पुतं कृतवान् भारतं यस्त्वं सर्वार्थ परिब्रह्मितं जिज्ञासितम् अधीतं च यत्तद् ब्रह्म सनातनम् अदाविचोषस्यात्मानम् अकृतार्थ इव प्रभो व्यासोवाच अस्त्येव मे सर्वमिदं त्वयोक्तं तदा विनात्मा परिदुष्यते मे तन्मूलम् अव्यक्तम् अगाधबोधं पृच्छामहे त्वा आत्मभवात्मबोधं सवै भवान् वेद समस्तगुह्यम् उपासित यत्पुरुष पुराणः परावरेश मनसैव विश्वं सृजत्यवत्यत्ति गुणैरसङ्गः त्वं पर्यटन अर्क इव त्रिलोकीम् अन्धश्चर्य वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मदो वृद्धिः स्नातस्य मे न्यूनमलं विचक्ष्व श्रीनारदवाच भवदा अनुदितप्रायं यशो बाहवदा मूलं येनैवासं न दृश्येते मन्ये तद्दर्शनं किलम् यदा धर्मादयश्च मुनिवर्याय अनिकीर्तितः न तदा वासुदेवस्य महिमा हि अनुवर्णितः न यत्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रकरणितकर्किचित् तत्पायसं तीर्थमुशन्ति मानसा न यत्र हंसा निरमन्ति उशिक्षयाः तत्पाक् विसर्गो जनदाघ विप्लवो यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामानि अनन्तस्य यशोऽङ्गितानि यत् शृण्वन्ति गायन्ति क्रीडन्ति साधवः नैष्कर्म्यम् अप्यच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् उत पुनः शश्वत अपत्रमेश्वरे न चार्पितं कर्म यदप्यकारणम् अधो महाबाह भवान् अमोगतृक् सुचिश्रव सत्यरुदो धृतव्रतः उरुक्रमस्य अखिल बन्धमुक्तये समाधिनाडस्मर तत्विचेष्टितं तदन्यथा किञ्चन यद्विवेक्षतः पृथक् तत्कृत रूपनामभिः न कुत्रचित् क्वापि च दुस्थितामदिः नवेदवादाः नौरिवास्पदं जिगुप्सितं धर्मकृते अनुशासदः स्वभावरक्तस्य महान् व्यतिक्रमः यत्वाक्यतो धर्म इति तरस्थितो न मन्यते तस्य निवारणं जनः वचक्षणो अस्यार्हति वेदितुं विभोः अनन्तबालस्य निवृत्ति तत्सुखं प्रवर्तमानस्य गुणैरनात्मनः तदो भवान्तर्शय चेष्टितं विभोः त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन् अभक्त्वा अधपतेत् तदो यदि यत्र क्व वा अभद्रम् अभुत्तमुष्य किं क्व वार्ता आप्तो अपचितं स्वधर्मदः तस्यैव हेदो न लप्यते यद् भ्रमदाम् उपर्यतः तल्लप्यते दुःखवदन् यतत् सुखं कालेन सर्वत्र गभीरं हसा न वै जनो जातु कदञ्चना व्रजेत् मुकुन्दसेव्यान्य वदङ्ग संसृतिम् स्मरन् मुकुन्दाङ्घ्रि उपगूहणं पुनः विहादमिच्छेन्न रसगृहो यतः इदं हि विश्वं भगवान् निवेतरो यदो जनस्थान निरोध संभवाः तत्ते स्वयं वेद भवस्तथा विवै प्रादेशमात्रं भवत प्रदर्शितं त्वमात्मना आत्मानम् अवेक्ष्य अमोगतृक् परस्य वंशः परमात्मनः कलाम् अजं प्रजातं जगदशिवाय तन् महानुभावाप्युतयो अधिकन्यदाम् इदं हि पुंसस्तव सुतस्य वा शिष्टस्य सूक्तस्य च बुद्धितत्तयोः अविच्युतो अर्थः कविभिर्निरूपितो यदुत्तमश्लोक गुणानुवर्णनम् अहं पुरादीत भवे भवमुने दास्यास्तु कस्याश्चन वेदवादिनां निरूपितो बालक एव योगिनां शुश्रूषणे प्रावृषि निर्विभिक्षतां देमय्यवेदाखिल चाबले अर्भगे दान्ते अततकीडनके अनुवर्तिनि चकुर्कृपां यत्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयो अल्पभाषिणी उच्छिष्टलेवान् अनुमोदितत्वचैः सकृष्म मुञ्चे तत् अपास्तकिल्बिषः एवं प्रवृत्तस्य विशुद्धचेतसस्तद्धर्म एवात्मरुचिः प्रचायते तत्र अनुभवं कृष्णकथा प्रकायताम् अनुग्रहेण अश्रुणम मनोहराः दाशत्तया मे अणुपदं विशृण्वतः दाशत्तया मे अनुग्रहेण अश्रुणम मनोहराः दाशत्तया मे अणुपदं विशृण्वतः प्रियश्रवस्यङ्ग मम अभवत् तस्मिन् सदा लप्तरुचिर्महामुने प्रियश्रवस्य अस्खलिता मतिर्मम ययाहं यदत् सदसत् स्ममाय्या पश्य मयि ब्रह्मणि कल्पितं परे इत्थं शरत्प्रावृषिका वृदुः इत्थं शरत्प्रावृषिका वृदु हरेर्विशुण्पदो मे अणुसमं यशोमूलम संगीत्यमाण मुनिभिर्महात्मभिः भक्ति प्रवृत्त आत्मरजस्तमोभः तस्यैवं मे अणुरक्तस्य प्रश्रितस्य हरेण सह सत्यदानस्य बालस्य तान्तस्य अनुचरस्य च ज्ञानं गुह्यतमं यत्तत् साक्षात् भगवदोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहं भगवतः वासुदेवस्य वेदसः मायानुभावम् अविदम् येन गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्म स्थावत्रय चिकित्सितं यदेश्वरे भगवति कर्म ब्रह्मणि भाविदम्
आमयो यश्च बोधानं जायते येन सुव्रत तदेव ह्यामयं द्रव्यं न पुनादि चिकित्सितम् एवं नृणां क्रियायोगः सर्वे संस्कृति हेतवः द एवात्म विनाशाय कल्पन्ते कल्पिता परे यदत्र क्रियते कर्म भगवत् परिदोषणम् ज्ञानं यत्त तदीनं हि भक्ति योग समन्वितं कुर्वाण यत्र कर्माणि भगवत् शिक्षया असकृत् गृह्णन्ति गुणनामानि कृष्णस्य अनुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रत्युम्नाय अनिरुद्धाय नमः संघर्षणाय च इति मूर्ति अभिधानेन मंत्रमूर्तिम् अमूर्तिकं यजते यज्ञपुरुषं स सम्यक् दर्शनपुमान् एवं स्वनिगमं ब्रह्मण्य अवेद्यम् अदनुष्ठितम् अदन्मे ज्ञानम् ऐश्वर्यं स्वस्मिन् भावं च केशवः त्वम् अप्यादप्रसुद विप्रसुदं विभो समाप्यते येन विदां बुभुत्सितम् आख्याहि दुःखैर्मुहुरत्तात्मनां संक्लेश निर्वाणम् उशन्ति नान्यथा श्री हरे नमः शर्म शरण नमः गोपिका जीवनस्मरण गोविंद गोविंद अथ षष्ठाध्यायः सुदवाच एवं निशम्य भगवान् देवर्षे जन्म कर्म च भूय पप्रच्छ तं ब्रह्मन् व्यासः सत्यवती सुतः व्यासोवाच भिक्षुभिर्विप्रवसिते विज्ञानद्रष्टुभिस्तव वर्तमान वयस्यात्ये तद किम् अकरोत् भवान् स्वायम्भुव कया वृत्त्या वर्तितं ते परं वयः कथं चेदम् उदत्साक्षिः काले प्राप्ते कलेवरं प्राकल्प विषयां वेदां स्मृतिन्ते सुरसत्तम न ह्येष व्यवधात् काल येष सर्प निराकृतिः नारदोवाच भिक्षुभिर्विप्रवसिते विज्ञानद्रष्टुभिर्मम वर्तमान वयस्यात्ये तदयेतकारशम् एकात्मजा मे जननी योषन् मूढाच्च किङ्करी मय्यात्मजा अनन्य खलु चक्रे च स्नेहा मय्यात्मजा अनन्य खलु चक्रे से स्नेहानुबन्धनं शाश्वतन्त्रण कल्प आसीत् योगक्षेमं ममेच्छति ईशस्य हि वसे लोको योषा दारुमयी यदा अहं च तद् ब्रह्मकुले ओशिवां सतापेक्षया दिग्देशकालव्युत्पन्नः बालक पञ्चहायिनः एकदा निर्गतं गेहात् दुहन्त्यं निशुगाम्पतिः सर्व अदशत् पदा स्पृष्टः कृपणां कालचोदितः तदा तदहम् ईशस्य भक्तानां समाभिप्सतः अनुग्रहम् अन्यमानः प्रादिष्टं दिशमुत्तरं स्फीतां जनपदांस्तत्र पुरक्राम रजाकरणे केडगर्भटवाडिश्च वनान् युगवनानि च चित्रतादो विचित्रातीन् इव भग्न भुजत्रुमान् जलाशयान् शिवजलान् नलिनी सुरसेविदाः चित्रस्वने परभद्रदैः विप्रमत्तु भ्रमरषयः नलवेणु सरस्तंभ कुशगीशक गह्वरम् एक एवादि यादो अहमत्राक्षम विपिनं महत्ते घोरं प्रतिभयाकारं व्यालोलक शिवाजिरं परिशान्तेन्द्रियात्माहं तृट्परिद बुभुक्षितः स्नात्वा पीत्वा हृदय नत्या उपस्पृष्टो गतश्रमः तस्मिन् निर्मणिज अरण्ये विपुलवस्थ आस्थितः आत्मनम् आत्मस्थं यदा शुद्धम् अचिन्तयं जायदश्चरणाम्बोजं भावनिर्जितचेतसा औत्कण्ड्याश्रुकलाक्षस्य हृत्यासीन्मे शनैर्हरिः प्रेमादिपर निर्भिन्न उलहांग अधिनिर्वृतः आनन्त संप्लवे लीनो न अवश्यम् उपयमुने रूपं भगवतो यत्तत् मनःकान्तं सुचावहम् अवश्यन्न सहस उत्तस्ते वैक्लव्य दुर्मणा इव तदुष्वस्तदहं भूयः प्रणिधाय मनोहृदि वीक्षमाण अविनावश्यम् अवितृप्त इवातुरः एवं यदन्तवचने मामाह अगोचरो गिरां गम्भीरश्लक्षणया वाचा सुच प्रशमयन्निव हन्तस्मिन् जन्मनि भवान् मां दृष्टुमिहार्हति अविभक्व कषायानं दुर्दशोहं कुयोगिनं सकृत्यदर्शितं रूपम् एतत् कामायते अनघ मत्कामशनगे साधुः सर्वान् मुञ्चति हर्चयान् सत्सेवया अदीर्घया दे जादामयि दृढामतिः हित्वा अवत्यमिमं लोकं गन्धमज्जनदामसि मदिर्मयि निपत्तेयं न विपद्येत कर्हिचित् प्रजासर्ग निरोधपि स्मृतिश्च मदनुग्रहात् एतावदुक्तो उग्रराम तन्महत् भूतं नभोलिङ्गम् अलिङ्गमेश्वरम् अहं च तस्मै महदां महीयसे शेषनामनामं विदते अनुकम्पितः नामानि अनन्तस्य हतत्रव पठन् गुह्यानि पत्राणि कृतानि च स्मरन् गां पर्यटं स्तुष्टमना गतस्पृहः कालं प्रदीक्षन् विमदो विमत्सरः एवं कृष्णमते ब्रह्मण्ये आसक्तस्य अमलात्मनः कालप्रादुरभूत्काले तडित् सौदामणि यदा प्रयुज्यमानि वैदां
शुद्धं बाहुपतिं धनुम् आरब्धकर्म निर्वाणः न्यवदत्त पाञ्चभौतिकः कल्पान्त इदम् आदाय शयाने अम्बस्युतन्पतः शिशयेश्वर अणुप्राणं विविशे अन्तरहं विभोः सहस्रयोगपर्यन्ते उत्थायेदं ससुक्षतः मरीचि मिश्र ऋषयः प्राणिभ्याहं च जग्निरे अन्तर्बहिश्च लोकं स्त्रीन् पर्यें यस्कन्दितव्रतः अनुग्रहान् महाविष्णोः अभिघातगति क्वचित् देवदत्तामिमां वीणां स्वरब्रह्म विभूषितं मूर्छयित्वा हरिकथां गायमानश्चराम्यहं प्रहायदस्व वीर्याणि तीर्थपादप्रियश्रवाः आहुदिव मे शीघ्रं दर्शनं यादि चेदसि एतत्याधुरचित्तानं मात्र स्पर्शेच्छयामुहुः भवसिन्धु प्लवो दृष्टः हरिचर्यानुवर्णनं यमादिभिर्योगपतिः कामलोप हदोमुहुः मुहुन्त सेवया यत् तदा आत्मत्तनशां यदि ये सर्वं तदिदम् आख्यातं यत्पृष्टोऽहं त्वया नघ जन्मकर्म रहस्य मे भवदश्चात्मदोषणं सुदुवाच एवं सम्भाष्य भगवान् नारदो वासवी सुतम् आमन्त्र्य वेणं रणयन् ययो यादृच्छिको मुनिः अहो देवर्षितन्योऽयं यत्कीर्तिं शान्गतन्मनः गायन्मात्यनिदं तन्द्रिया रमयदि आधुरं जगत् श्री हरे नमः शर्म शरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ सप्तमोऽध्यायः शृणुवाच निर्गतेन अर्धे सुत भगवान् बादरायणः श्रुतमस्तदभिप्रेतं तत् किम् अहुरोत् विभुः सुतोवाच ब्रह्मणत्यां सरस्वत्याम् आश्रमः पश्चिमे तटे सम्याप्रास इति प्रोक्त ऋषीणां सत्रवर्तनः तस्मिन् स्व आश्रमे व्यासो बदरीषण्डमण्डिते आसीनो उपस्पृश्य प्रणिदत्यो मनस्पयं भक्तियोगेन मनसि सम्यक् प्रणिहिते अमले अवश्यत्तु पुरुषं पूर्वम् अयं च तत् अभाषयाम् अभाषयाम् तया सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परो अभि मनुते अनर्थं तत्त्वं चाभिपत्यते अनत्वोपशमं साक्षात् भक्तियोगम् अदोक्षजे भक्तियोगम् अदोक्षजे लोकस्य अजानतो वित्वं चक्रे सात्वत संहितां यस्यां वैश्रूयमाणायां कृष्णे सूर्यमाणायां कृष्णे परमपुरुषे भक्तिरुत्पत्तिते पुंसः शोकमोहभयावः ससंविदं बाहवतीं कृत्वानुक्रम्य चात्मजं सुखमत्यापयामास निवृत्तिनिरतं मुनिः शृणुवाच शृणुवाच सवै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कश्यप बृहतिं येदाम् आत्मरामः समप्यसत् सुदवाच आत्मरामश्च मुनियो निर्गन्ध अप्युरुक्रमे कुर्वन्त्यहैदुगिं भक्तिम् इत्थं बोधगुणो हरिः हरेर्गुण अक्षिप्तमदिः भगवान् बादरायणिः अत्यगान् महदाख्यानं नित्यं विष्णुजनप्रियः परीक्षितो अददादिर्षेः जन्मकर्म विलापनं संस्थं च पाण्डुपुत्राणां भक्ष्य कृष्णकदोदयं यदा मृते कौरवसञ्चयानां वीरेश्वरो वीरगतिं गदेशुः बृहोदरावित्त कदा विमर्शः भक्नोर्दण्डे धृतराष्ट्रपुत्रे भर्तुप्रियं द्रौडिर्दिष्पश्यन् कृष्णासुदानां स्वपदां शिरांसि उपाहरत् विप्रियं ये तस्या जुगप्सितं कर्म विकर्हयन्ति माता शिशूनां नितनं सुदानां यशम्य घोरं परितप्यमाणां तदा रुदत्पाष्पकलाकुलाक्षि तां सान्त्वयन्नाह किरीटमाली तदा सुचच्च प्रभुजामि भृत्रे यद्ब्रह्मपन्तो शिर आददायिनः गाण्डीवमुक्तिर्विशिखिर्उवा हरे हरे त्वाक्रम्य यस्नास्यसि तक्तपुत्र इति प्रियं वल्कविचित्रजल्पैः ससान्त्वयित्वा अच्युतमित्रसूदः अन्वत्रवतंसित उक्रदन्व कविध्वजो गुरुपुत्रं रथेन तमापदं तत्स विलक्ष्य दूरात् कुमारोहत्विघ्न मुना ददेन परात्रवत्प्राणपरिप्सुरुर्व्यां यावद्गमं वृत्रवयात् यथार्कः यदा शरणम् आत्मानम् ऐक्षत शान्तवाजिनम् अस्त्रं ब्रह्मशिरोमेन आत्मत्राणं तुजात्मजः अधोस्पृश्य शरणं सन्ददे तत्समाहितः अजनन् उपसंहारं प्राणकृच्छ उपस्थिते तदप्रादुष्कृतं तेजः प्रचण्डं सर्पदो दिशं प्राणापदम् अभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः अर्जुनोवाच कृष्ण कृष्ण महाबाहो भक्तानाम् अभयङ्कर त्वमेको दह्यमानानाम् अपवर्को असि संसुदेः त्वमात्य पुरुष साक्षात् ईश्वर प्रकृते परः मायां वितस्य चिक्तत्य कैवल्ये स्थित आत्मनि स एव जीवलोकस्य मायामोहितचेतसः विदत्स्य स्वेन वीर्येण श्रेयो धर्मादिलक्षणं
तदायं चावतारस्ते भवभार जिहेशया स्वाणं चाणन्य भावाणम् अनुध्यानाय च सकृत् किमिदं स्वित्कुदो वेदे वेदेव न व्यत्यहं सर्वोदमुखम् आयाति देजः परमदारुणं शिवहानुवाच वेत्तेन्द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितं नैवासु वेदसंहारं प्राणबाध उपस्थिते नश्यस्य अन्यतमं किञ्चित् अस्त्रं प्रत्यवकर्षणं ब्रह्मस्त्रतेज उन्नतम् अस्त्रज्ञो ह्यस्त्रतेजसा सुदवाच श्रुत्वा भगवता प्रोक्तं पाल्गुणं परवीरः स्पृष्ट्वापस्तं परिक्रम्य ब्राह्मं ब्राह्माय सन्तते समहत्योऽन्योन्यम् उभयोः तेजसि सरसम्प्रते आवृत्य रोदसी कंच अवृषादे अर्कवह्निवत् दृष्ट्वास्त्र तेजस्तु तयोः त्रिं लोहान् प्रदहन् महत् दह्यमाना प्रजा सर्वाः साम्वर्तकम् अमंसतं प्रजोपप्लवम् आलक्ष्य लोहव्यधिकरं चदं पदं च वासुदेवस्य सञ्चहारार्जुनो त्वयं तदा असत्य तरसा दारुणं गौतमी सुतं भवन्तामश्च रक्षः पशुं रक्षणया यथा शिबिराय निनेशन्तं धाम्ना मत्वा रिपुं बलात् राहार्जुनं प्रकुपितो भगवान् अम्बुजक्षणः मैनं पार्थार्हसि त्रादं ब्रह्मपन्तव्यं जहि यो असौ अनागसः सुप्तान् अवधिर्निशीपु बालकान् मत्तं प्रमत्तम् उन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरदं गीतं न रिवं हन्ति धर्मवित् स्वप्राणान्य परप्रणहि प्रभुष्णत्यक्रणकलः तत्पदस्तस्य हि श्रेयः यद्दोषाद्यात्यदपुमान् प्रदर्शुतं च भवदा प्राञ्जलिः शृण्वदो मम आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः यस्ते मानिनि पुत्रः तादृशो वद्यतां पाप आददायि आत्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलवांसनः एवं परीक्षिता धर्मः पार्थ कृष्णेन चोदितः नैचतन्तं गुरुसुतं यद्यपात्महनं महान् अदो वेत्य स्वशिबिरं गोविन्द प्रियसारथिः न्यवेदयत्तं प्रियाये शोषन्त्य आत्मजान् हदान् तदा आहृतं पशवत् पाशवत्तम् अवाङ्मुखं कर्म जुगुप्सितेन निरीक्ष्य कृष्ण अवकृतं कुरो सुतं वामस्वभाव कृपया नाम च उवाच च स हन्त्यस्य बन्धनानयनं सदी मुच्यतां एष ब्राह्मण निद्रां गुरुः सरहस्य धनुर्भेदः सत्कोपसंयमः अस्त्रग्रामश्च भवदा शिक्षितोत यदनुगृहात् स एष भगवन्तो द्रोणः प्रजारूपेण वर्तते तस्यात्मनो अर्थं प्रत्यास्ते नान्मुखात् वीरसुकृभि तद्धर्मज्ञ महाभाग भवद्भिर्गौरवं कुलं प्रजनं नार्हति प्राप्तं भोज्यं वन्त्यम् अभिक्षसः मा रोदितस्य जननी ओदुमि पदिदेवता यदाहं मृतवत्सा अर्ता रोदिमि अश्वमुखी मुहुः यैः कोपिदं ब्रह्मकुलं राजेन्द्रराजितात्मभिः तत्कुलं प्रदहत्याशु चाणुबन्तं सुचार्पितं सुदुवाच धर्म्यं न्यायं सगर्णं निर्बलीकं समं महत् राजा धर्मसुदो राज्ञः प्रत्यनन्दत्वचोत्वचः नहुल सहदेवश्च यूदानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्ये याश्च योषितः तत्र अहमर्षितो भीमः तत्र आह अमर्षितो भीमस्तस्य श्रेयान् पदस्मृतः न भर्तनात्मनश्चार्ते यो अहन्न सुप्तान् शिशुन्व्रता निशम्य भीम कथितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युः इदमाह असन्निव श्रीकृष्णोवाच ब्रह्मबन्धुर्न हन्तव्य आददाये पदार्हणः मयि उभयम् आम्नादं परिवाहि अनुशासनं कुरु प्रदर्शुतं सत्यं यत्तत् सान्त्वयता प्रियं च भीमसेनस्य पाञ्चाल्या मह्यमेव च सुदोवाच अर्जुन सहसा आज्ञाय हरिर्हार्तम् आदासिना मणिं जहार मूर्तन्यं तेजस्य सहमूर्तजं विमुच्य रशनाबत्तं बालहत्य हतप्रभं तेजसा मणिना हीनं शिबिरान् निर्यापयत् वपणं द्रविणादानं स्थानं निर्यापणं दत्तदा एष हि ब्रह्मबन्धुना मदो नान्यो अस्ति दैहिकः पुत्र सोहातुरा सर्वे पाण्डवा सह कृष्णया स्वाणां मृदानं यत्कृत्यं चक्रुर्निर्हणादिकं श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ अष्टमोऽध्यायः सोदुवाच आदित्य सम्प्रदायानां स्वाणां उदकमिच्छतां दातुं स कृष्ण गङ्गायां पुरस्कृत्य स्त्रियः देनिनी योदकं सर्वे विलप्य च वृषं पुनः आप्लदा फलिपादाब्ज रजबूधसदिजले तत्रासीनं गुरुपतिं धृतराष्ट्रं सखानुजं गान्धारीं पुत्रशोकात्तं प्रतां कृष्णं च माधवः सान्त्वयामास मुनिभिः हतबन्तून् सुचार्पितान् भूदेशकालस्य गतिं दर्शयन् अप्रतिक्रियां
साधयित्वा अजातशत्रोः स्वं राज्यं कृतवीर्हृदं घादयित्वा असुदोराक्त्यः कचस्पर्शक्षदायुषः याजयित्वा अश्वमेधस्तं त्रिभिरुत्तमकल्पैः तत्यश पावनं दिक्षु सदमन्योर्विवादनोत् आमन्त्रे पाण्डुपुत्रंश्च शैनयो उत्तम संयुतः त्वयिवैणादिभिर्विप्रैः भोजितैः प्रतिभोजितः गन्तुं कृतमतिर्ब्रह्मण्य द्वारकं रथमास्थितः उबलेभे अभिधावन्तीम् उत्तराम भयविह्वलाम उत्तरवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं तदभयं पश्ये यत्र मृत्युः परस्परम् अभित्रपति मामेश सरस्तप्ता यशो विभो कामं दहतु मां नाद मामे गर्भो निवात्यताम् सोदवाच उपदार्य वचस्तस्य भगवान् भक्तवत्सलः अपाण्डवम् इदं कर्तुं द्रोणिरस्त्रम् अभुत्यत तर्ह्यवाद मुनिश्रेष्ठ पाण्डव पञ्चछायकान् आत्मना अभिमुखान् दिक्तान् आलक्ष्य अस्त्रान् उपादतुः व्यसनं वीक्ष्य तद्देशम् अनन्य विषयात्मनां सुदर्शनेन स्वास्त्रेण स्वाणं रक्षत् पितात् विभुः अन्तस्तः सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमाय्या आवृणत् गर्भं द्वैराट्या कुरुतन्तवे यत्यप्रस्त्रं ब्रह्मशिरस्तु अमोघं च प्रतिक्रियं वैष्णवं तेज आसाद्य समसाम्यद् बृहत्वः मामंस्त हेदताश्चर्यं सर्वाश्चर्यमये अच्युते यैदं माया देव्या सृजत्यवतिहन्त्य च ब्रह्मतेज विनिर्मुक्तैः आत्मजैः सखकृष्णया प्रयाण अभिमुखं कृष्णम् इदमाह भृता सती कुन्दिवाच नमस्य पुरुषं सत्त्वा आद्यमेश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितं माया जवनिकाच्छन्नम् अज्ञा अदोक्षजम् अव्ययं न लक्ष्यसे मूढतृषा नडो नाट्यतरो यदा तथा परमहंसानां मुनिनाम् अमलात्मनां भक्तियोग विधानार्थं कथं पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविन्दाय नमो नमः कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविन्दाय नमो नमः नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांग्रये नमस्ते पंकजांग्रये यदा ऋषिकेशकलेन देवकी कंसन वृत्तादिचिरं सुचार्पिता विमोचिताहं च सखात्मजा विभो त्वयैव नादेन मुहुर्विवद्गणात् ईशान् महाग्ने पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रदः मृदे मृदे अनेक महारथास्त्रदः द्रौण्यस्तदश्चास्म हरे अभिरक्षिताः विपदसन्दुनशस्तत् तत्र तत्र जगद्गुरो भवदो दर्शनं यस्यात् अपुनर्भव दर्शनं जन्मैश्वर्यस्तश्रीभिः येदमानमदपुमान् नैव अर्हत्य अभिदातुं वैत्वम् अकिञ्चन गोचरं नमोऽकिञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपदये नमः मन्ये त्वं कालमीशानम् अनादिनिधनं विभुं समं चरन्तं सर्वत्र भूतानं यन्विदः कलिः न वेद कश्चित् भगवन् चिकीर्षितं न वेहमानस्य नृणां विडम्बनं न यस्य कश्चित् दयितो अस्ति कस्यचित् द्वेषश्च अस्मिन् विषमा मदिनृणां जन्मकर्मश्च विश्वात्मन् अजस्य अहर्तरात्मनः दिव्यङ्गृ ऋषिषु यादसु तत् अत्यन्त विडम्बनं गोप्यादिते त्वयि कृता कसितामतावत् यादे दशाश्रु कलिराञ्छन सम्प्रमाक्षं वक्त्रन्विनीय भयभावनया स्थितस्य सामं विमोहयेदिभिरपि यद्बिभेदि केचिदाहराजं चादं पुण्यश्लोकस्य कीर्तये यदोह प्रिय सन्भवाये मलयस्यैव चिन्तनम् अपरे वसुदेवस्य देवक्यां याचितोऽप्यघात् अजस्तमस्य क्षयमाय वदाय च सुरत्विषां भारावधारणा यान्ये भुवनावि यवो ददौ सीदन्य भूरिपारेण जातो ह्यात्मभुवार्तितः भव्यस्म कृष्यमाणानाम् अविद्या कामकर्मभिः श्रवणस्मरण अर्हाणि करिष्यन्निधि केचन शृण्वन्ति गायन्ति गृह्णन्ति अभिक्ष्णसः स्मरन्ति नन्तन्ति दवे हिदं जनः देव पश्यन्ति अचिरेण तावकं भव प्रवाहो उपरमं पदाम्बुजम् अप्यत्यनस्त्वं सकृते हितप्रभो जिहाससि स्वित् सुहृदो अनुजीविनः येषां न चान्यत् भवतः पदाम्बुजात् परायणं राजसु योजितां हसाम् के वयं नाम रूपाप्यं यदिभिः सह पाण्डवाः भवदो अदर्शनं यर्हि ऋषिगानां विवेसितुः ज्ञेयं शोभिष्यति तत्र यदेदानीं गदाधरः तत्पतिरङ्गितापादे स्वलक्षण विलक्षितः इमे जनपदा स्वत्तः शुभकौषधिविरुद्धः अणतृणत्युतन्वन्तो ह्येदन्ते तव वीक्षितैः अद विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेशमे स्नेहपाशमिमं चिन्ते दृढं पाण्डुषु विष्णुषु त्वयि अनन्य विषया मदिः मधुर्मधुपदे असकृत् नदिमुत्पहता दत्ता गंगे बहु முதன்வதே ஸ்ரீகிருஷ்ண கிருஷ்ணசக விஷ்ணு ரிஷப அவனித்திற்கு ராஜன்ய வம்சத்தகனா அனுபவர்க்கு வீத்யா गोविंद ओत्विज सुराति हवरावतारा योगेश्वर अखिल गुरु भगवन् नमस्ते योगेश्वर अखिल गुरु भगवन् नमस्ते योगेश्वर अखिल गुरु भगवन् नमस्ते नारायण अखिल गुरु भगवन् नमस्ते योगेश्वर अखिल गुरु भगवन् नमस्ते सुदवाच
प्रतियत्तुं कलपतिः परिणुदाखिलोदयः मन्दं जहास वैकुण्ठः मोहयन्निव मायया दाम्बाडम् इति उपामन्त्र्य प्रवेश्य गजसाह्वयं श्रियश्च स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः व्यासात्यैश्वर्यहाग्नेः कृष्णेन अद्भुतकर्मणा प्रबोधित अभीतिहासैः नाबुध्यते सुचार्पितः आहराज धर्मसुतः आहराज धर्मसुतश्चिन्तयन् सुहृतां पदं प्राकृतेन आत्मना विप्राः स्नेहमोह वशं गतः अहो मे पश्यतज्ञानं हृदिरूढं दुरात्मनः पारक्यस्यैव देहस्य बह्य मे हक्षिः निर्हताः बाढत्वज सुहृत्मित्र पितृभ्रातृ गुरुतृहः नमेस्यान् निरयान् मोक्षो ह्यभि वर्षायुधायुधैः नयनो रक्त प्रजापत्तुः धर्मयुक्ते वधो सत्विषाम् इति मे नदो बोधाय कल्पते शासनं वचः स्त्रीणां मत् हतपन्तॄणां द्रोहो यो असुविहोतितः कर्म विग्रहमेदीये नाहं कल्पो व्यवोहितं यदा पंगेन पंगाम्बः स्वर्या वा सुराकृतं बोधहत्यं तदैवैकां न यज्ञर्माष्टुमर्हति श्री हरे नमः श्री नमः श्री नमः वो विहार जीवनस्मरण गोविंद गोविंद अद नवमोऽध्यायः सुदवाच इति भीत प्रजाद्रोहात् सर्वधर्म विवत्सया अदो विनशनं प्रागात् यत्र देव व्रतो अपदत्ते तदा ते भ्रातर सर्वे सतस्मैः स्वर्णभूषितैः अन्वगच्छन् रथे विप्रः व्यासदौम्यादयस्तदा भगवानपि विप्रश्रे रथेन सधनञ्जयः सदर्विरोच्यत नृपः कुबेर इव गुह्यगैः दृष्ट्वा निवेदितं भूमौ दिवश्चितं युवामृतं प्रणिमुः पाण्डवा भीष्मं साणुघः सखचक्रेण तत्र ब्रह्मऋषये सर्वे देवऋषयश्च सत्तम राजऋषयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम् अर्बुदो नारदोऽयं भगवान् बादरायणः बृहतस्व भरद्वाजः शिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदः त्रिदो कृत्समदो असितः अक्षिवान् गौतमो अत्रिश्च कौशिक अदसुदर्शनः अन्यच्च मुनियो ब्रह्मराधातयो अमलः शिष्यरूपेद आचक्मुः कश्यपाङ्गिरसातयः तान् समेतान् महाबाहान् उपलप्य वसुत्तमः पूजयामास धर्मज्ञः देशकाल विभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदयस्थं पूजयामास मायया उपात्तविग्रहम् पाण्डुपुत्रान् उपासीनान् प्रश्रय प्रेम संगदान् अप्याशिष्ट अनुरागाश्रैः अन्धिबोधेन चक्षुषा अहो कष्टमहो न्यायं यद्योऽयं धर्मानन्तरः जीवितुं नार्हति क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थिते अतिरते पाण्डौ वृथा बालप्रजावधुः युष्मत्कृते बहुन् क्लेशान् प्राप्ता दोहपदी मुहुः सर्वं कालकृतं मन्ये भवतां च यतप्रियं सबालु यत्वशे लोहो वायोरिव गणावलिः यत्र धर्मो सुतो राजा कदा बाणिर्मृगोदरः कृष्णास्त्रिकाण्डिवं चापं सुहृत्कृष्णस्तदो विपत् न शस्य कर्कचित् राजन् पुमान् वेद विदित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोभिः तस्मादिदं दैवतन्त्रं व्यवस्थ्य वरदर्शवम् तस्या अणुविहितो अनादा नादपाहि प्रजाप्रभो येष वै भगवान् साक्षात् आद्यो नारायण पुमान् मोहयन् मायया लोकं गूढश्चरति विष्णुषु अस्यानुभावं भगवान् वेदकुह्यतमं शिवः देवर्षि नारद साक्षात् भगवान् कपिलो नृप यं मन्यस्य माधुर्यं प्रियं मित्रं सुहृत्तमम् अहरो सचिवं दूतं सौहृदादत सारथिं सर्वात्मनः समतृषो ह्यत्वय सनः कृतेः तत्कृतम् अधिवैषम्यं निरपत्यस्य न क्वचित् तदाप्येकान्तभक्तेषु पश्य भूप अनुकम्पितं यन्मे असुत्यजः साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कले वरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षतां कले वरं यावदिदं हिनोम्यहं प्रसन्नहास अरुणलोचनोल्लसन् मुखं भुजोद्यान पदश्चतुर्भुजः सुदवाच युधिष्ठिरः सदाकर्ण्ये शयनं सरपञ्जरे अपृच्छत् विविधान् धर्मान् ऋषीणां चाणुशृण्वतां पुरुषस्वभावविहितान् यदा वर्णं यदा श्रमं वैराग्यरागो उपाधिप्याम् आम्नोदो उभयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मं विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोभयान् यदा मुने नानाख्यान इतिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनः चन्द्रमृत्योः वाञ्छितस्तु उत्तरायणः तदोपसंहृत्य गिरसहस्रनिः विमुक्तसङ्गमण आदिपुरुषे कृष्णे रसत्पीतबले चतुर्भुजे पुरस्थिते
अमृतदृक् व्यधारयत् विशुद्धया धारणया हदा सुभः तदीक्षयैवासु कदा युधव्यदः निवृत्त सर्वेन्द्रिय वृत्तिविप्रमः दृष्टावचन्यं विसृजत् जनार्दनम्। श्री भीष्मोवाच इति मध्यरूपकल्पिता वितृष्णा भगवती सात्पदपुङ्गवे विपुम्नि स्वसुखमुपगते क्वचित् विहर्तुं प्रकृतिमुपयुषि यद्भव प्रवाहः त्रिभुवनगमनं तमालवर्णं रविकरगौरवराम्बरं तदाने अपुरलकुला प्रधानलाब्जं विजयसखे रधिरस्तमे अनवद्या इति दुरकरच विदुम्रविक्ष्वक् हचलरिदसमवादि अलङ्कृतास्ये मम निशित शरीर विभित्यमान त्वचबलसत्कवचे अस्तु कृष्ण आत्मा सपति सखिवचो निसंजनबध्ये निजपरयोर्बलयोर् रथं निवेश्य स्थितवति परसैनिकाय रक्षण हृतवति पार्थ सखे रतिर्ममास्तु व्यवहित प्रतनामुखं निरीक्ष्य स्वजनवदात् विमुखस्य दोषबुद्ध्या हुमतिमहरत् आत्मविद्यया यः चरणरतिः परमस्य तस्य मे अस्तु स्वनिगमम् अपहाय मत्प्रतिज्ञां हृदम् अधिकत्वम् अवप्लुतो रतस्थः त्रुतदतु चरणोप्यया चलद्गुः हरिरिव हन्तमिवं गतोत्तरीयः शीतविशिखहदो विशीर्णदंशः शतज परिप्लुत आदतायनो मे प्रसवम् अभिससार मत्पदात्तं स भवति मे भगवान् गतिर्मुखन्तः विजयरथ कुटुम्ब आततोत्रे तृतहयरश्मिनि तत्क्षयक्षणीये भगवति रतिरस्तु मे मुमुक्षोः यमिह निरीक्ष्य हदा गदाः स्वरूपं ललितगतिविलासवल्गुहास प्रणय निरीक्षण कल्पितोरुमाणाः कृतमणि कृतवत्य उन्मदान्ताः प्रकृति महन् किल यस्य गोभवत्वः मुनिगण नृपवर्य संकुले अंध सदसि युधिष्ठिर राजसूय येषाम् अर्हणमुपवेद ईक्षणीयो मम दृशिगोचर एष आविरात्मा तमिमम् अहमजं शरीरभाजं हृदि हृदि दिष्टितम् आत्मकल्पितानां प्रतिदृशमिव नैकदार्कमेकं समधिकतो अस्मि विदूत भेदमोहः सुदुवाच कृष्ण एवं भगवती मनोभाग दृष्टिवृत्तिभिः आत्मनि आत्मानम् आवेश्य स्वान्दस्वास उपारमत् संवत्यमानम् आज्ञाय विश्वं ब्रह्मणि निष्कले सर्वे बभूवुस्ते दूष्णिं वयं सेव दिनात्यये तत्र दुन्दुभयो नेदुर् देवमानव वादितः शशंसुः साधवराज्ञां कात्पेदुः पुष्पवृष्टयः तस्य निर्हरणादेने संवरितस्य भार्गवे युधिष्ठिर कारयित्वा मुहूर्तं दुःखिता अभवत् दृष्टवर्मुनयो हृष्टः कृष्णं तद्गुह्यनामभिः तदस्य कृष्णहृदयाः स्वाश्रमान् प्रयुः पुनः तदो युधिष्ठिर गत्वा सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्राचाणुवदो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृवैदामहं विभुः। इति श्रीमद्बाहुदेव महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिर राज्य प्रलम्बो नाम नवमोऽध्यायः। श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिकाजनस्मरण गोविंद गोविंद। अथ दशमोऽध्यायः शृणुवाच हत्वा स्वरिक्तस्पृत आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुज प्रत्यवरुत्तभोजनः कथं प्रवृत्त किम् आहारशित्ततः सोदुवाच वंशं पुरर्वंशदवाक्नि निष्कृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमनः बभूवः। निशम्य वैष्णोक्तम् अदाच्युतोक्तं प्रवृत्तविज्ञान विद्युत विप्रमः शशास कामेन्द्र युवाजिताश्रयः परित्युवान्तम् अनुजानुवर्तितः कामं भवश्च पर्जन्यः सर्वकामदुगामहि शिशिचुः स्म प्रजान् गावः पयसोदस्पतिर्मुदा नत्य समुद्रग्रह्यः सवनस्पतिभिरुतः फलन्त्योषधयः सर्वाः कामम् अन्वृदो तस्य वै नादय व्याधय क्लेश दैवबोधात्महेदवः अजातशत्रौ अभवन् जन्तुनाप्राक्तिकर्षचित् उषित्वा शास्तिन पुरे मासान् कदिपयान् हरिः सुहृदं च विशोगाय स्वसुश्च प्रियगाम्यया आमन्त्र्यचाप्यनुज्ञातः परिष्वज्य अभिवाद्यतम् आरुरोह रथं कैश्चित् परिष्वक्त अभिवादितः सुभद्रा द्रौपदी कुन्दी विराटतनया तथा गान्धारी धृतराष्ट्रश्च योत्सुर्गौतमो यैमौ मृगोदरश्च दौम्यश्च स्त्रियो मत्स्य सुधातयः न शेखिरे विमुख्यन्तो विरहं शार्गतन्मलः सत्सङ्गन्मुक्तदुत्सङ्गो आदुनोत्सहदे बुधः इत्यमानं यशोदस्य सकृतागण्यरोचनं तस्मिन् यस्तदिह पार्थः सहेरण विरहं कथं दर्शनस्पर्शसंलाभ शयनासनभोजनैः सर्वे ते अनिमिषैः कमलधृतचेतसः वीक्षन्तः स्नेहसम्पत्ता विशलस्तत्र निरन्तम् उद्गलबाष्पम् औत्कण्ठ्यात् देवकी सुते निर्यातहारान्नो अभद्रमिति
स्यात् बान्धवस्त्रियः मृदङ्गसङ्गभेर्यश्च वीणाफणवगोमुखः तुन्दुर्याणककण्डात्य नेतुतुन्दुभयस्तदा प्रासादशिखरारूढः गुरुणार्यो तदृक्षया पौरुषो कुसुमै कृष्णं प्रेमवीडास्पदे क्षणः सितादपत्रं चक्रः मुक्तादाम विभूषितं रत्नदण्डं कुडाकेशः प्रियः प्रियतमस्यः उत्तव सात्विकश्चैव व्यजने परमाद्भुते विहीर्यमाण कुसुमैः रेजे मधुपदिपदिः अश्रुयन्दाशिष सत्याः तत्र तद्विजयरितः नानुरूपाणुरूपश्च निर्गुणस्य गुणात्मनः अन्योन्यम् आसीत् संकल्पः उत्तमश्लोकचेतसं गौरवेन्द्रपुरस्त्रीणं सर्वश्रुतिमनोहरः सवैकिलायं पुरुषः पुरातनः ये एक आसीत् अविशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मनिषि सुप्तशक्तिषु स एव भूयो निजवेद्य चोदितं स्वजीवमाया प्रकृतिं सुसूक्ष्मतिम् अनाम रूपात्मनि रूपनामनि विदित्समानो अनुससार शास्त्रकृते सभा अयं यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमादरेश्वरः पश्यन्ति भक्त्युत्कलितामलात्मना अन्वेष सत्त्वं परिमाष्टुमर्हति सभा अयं सख्यनिगीत सत्कदो वेदशुकुह्यश्च गुह्यवादिभिः एक ईशो जगदात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमो धियो नृपा जीवन्ति तत्रैष हि सत्पदः किल दत्ते भगं सत्यं हृदं दयां यशो भवाय रूपाणि तदत्युगे युगे अहो अलम श्लाघ्यतमं यदोकुलम् अहो अलम पुण्यतमं मधुर्वनं यदेश पुंसां ऋषभः श्रियपदिः स्वजन्मना चङ्क्रमणेन चाञ्चति अहो बदस्पर्यसस्तिरस्करी कुशस्थले पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुगृहेशिदं स्मितावलोकं स्वपदिं स्मयत् प्रजाः नूनमृतस्नानहुदादिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति या सख्यातरामृतं मुहुः रजस्त्रियः सम्मुहुर्यदाशयाः या वीर्यशुल्केन हदा स्वयंवरे प्रमत्य चैत्य प्रमुखान् हि सुष्मिनः प्रत्यम्न साम्बाम्ब सुधादयो अपराः याश्च हृदा भौमोपदे सहर्षशः यदा परस्थित्वम् अपस्तपेशलं निरस्तशोचं पदसाधु कुर्वते यासां गृहात् पुष्करलोचनोपदिः न जात्वपैत्या हृदि स्पृशन् एवं विधा कथन्तीनां सगिरः पुरयोषितं निरीक्षणेन अभिनन्तन् सस्मितेन ययो हरिः अजातशत्रुप्रदलां गोविदाय मधुत्वशः परेप्य संगीतस्नेहात् प्रायुङ्क्त चतुरङ्गिनीं अदूरा गतान् सौरिः कौरवान् विरहादुरान् सन्निवर्त्य दृढं स्निग्धान् प्रायत्तस्म नगरीं प्रियैः उरुजाङ्गाल पाञ्चालान् सूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानत मरुदन्वम् अधिक्रम्य सौवीरा वीरयो पराम् आनत्तान् भार्गवोपागान् शान्तबाहो महारमणाक्विभुः तत्रत्यैः हरिः प्रत्युत्युदार्हणः सायं वेजे दिशं पश्चात् गविष्टोगं गतस्तदा श्याले नमः शर्मः गोपिका जमनस्मरणं गोविंद गोविंद अति एकादशोऽध्यायः सुदवाच आनन्तं स वपोव्रज श्रुतान् जनपदान् स्पगान् तत्त्वतरवरं तेषां विषादं समयन्निव स उच्चकाशे तवलो धरो अप्युरक्रमस्य आदरसोणसोणिम तात्मायमानः करकञ्च सम्बुडे यथाब्ज षण्टे कलहंस उत्स्वनः तम् उपस्पृत्य निर्दमन् जगद्भयावहं प्रत्युच्चयुः प्रजा सर्वा भर्तृदर्शनरासः पत्रोपनीत बलयो रवे दीपं विवातृतः आत्मरामं पूर्णकामं नित्यलाभेन नित्यता प्रीत्युत्पुल्लमुखा प्रोचुः हर्षगत्कथया गिरा पितरं सर्वसुकृतम् अवितारं विवार्भगाः अदास्मदेनाथ सताङ्घ्रिपङ्कजं विरिञ्च वैरुञ्च सुरेन्द्रवन्दितं पलायनं क्षमं विहच्यतां परं न यत्र कालः प्रभवेत् परप्रभुः भवायनस्त्वं भवविश्वभावन तमेव मादाद सुहृत्पदिप्यता तम सत्कुरुर्न परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाद भवदास्म यत्त्वयं त्रैविष्टबाणमपि दूरदर्शनं प्रेमस्मितस्निग्ध निरीक्षणानं पश्यमि रूपं तव सर्वसौभगं यर्ष्याम्बुजाक्ष आवससार वो भवान् पुरुन् मधुन् वाद सुहृतदृक्षयां तत्र कोटि प्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत
यदि चौधरीदा वाचः प्रचारणं भक्तवत्सलः शृण्वाणो अनुग्रहं दृष्ट्या विदन्वन्न प्राविशत्पुरी में मधुभोज तसार्कारक उग्रांधक वृष्णिभिः आत्मतुल्य बलिर्गुप्तं नागिर्भोगवतीमिव सर्वत्र सर्वविभव पुण्यवृक्षलताश्रमैः उद्योगभवनारामैः मृदपद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणं क्षत्रध्वज पदाकाक्रैरन्धः प्रतिहतादपां सम्मार्जित महामार्ग अत्यापनक चत्वराम सिक्तं गन्धजलैरुक्तं फलपुष्पाक्षताङ्गुरैः त्वारि त्वारि ग्रहणं च तत्यक्षतफलेक्षुभिः अलङ्कृतं पूर्णकुम्भिः बलिभिर्धूपदीपैः निशम्य प्रेष्ठमायान्तं वसुदेवो महामणः अकुलचोक्रसेनश्च रामश्चात्पुतविक्रमः प्रत्युम्नचारुदेष्णश्च साम्बो जाम्बवतीसुतः प्रहर्षवेकोच्च शितशयनासनभोजनाः वारणयन्त्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः संगदुर्यनादेन ब्रह्मकोशेन चात्रुतः प्रत्युजग्मु हृदयशिष्टः प्रणयाघतसत्त्वसः वारमुख्याश्च सदसो यानिस्तत्तक्षणोत्सुकाः असत्कुण्डलनिर्बाध खगोलवदनश्रियः नडदत्तकगन्धर्वः सोदमाकदवन्तिनः गायन्ति चोत्तमश्लोकः चरितान्यद्भुतानि च भगवस्तत्र बन्धूनां पौराणम् अनुवर्तिनं यदा विद्युपसङ्गम्य सर्वेषामाणमादते रह्वा अभिवादनश्लेष हरस्पर्शस्मिदेक्षणैः आस्वास्य चास्पभागेभ्यो वरिश्चाभिमतिर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैः स्तविरैरपि आशीर्भिर्युज्यमानो अन्ये वन्दिभिश्चाविशत्पुरं राजमार्गं गदे कृष्णे द्वारकाया कुलस्त्रियः हर्म्यारुरुहुर्विप्र तदिक्षणमहोत्सवः नित्यनिरीक्षमाणं यदपि द्वारकोगसं नैव तृप्यन्ति हीदृशः श्रियो दामङ्गमच्युतं श्रियो निवास यस्योरः पाणभद्रं मुखं दृशां बाहवो लोक बालानां सारङ्गाणां पदाम्बुजं सिद्धादपत्र वचनिरुपस्कृतः प्रसूनवर्षिरभिवर्षितपदि विशङ्गवासा वनमालया बभौ यदा गणा यदोर्कोडपचापवैद्युतिः प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः भवन्ति शिरसा सप्तदेवैः प्रमुखा मुदा दापुत्रमङ्गमारोप्य स्नेहश्नुतपयोतरः हर्षविक्वलितात्मानः शिशिचूर्नेत्रजलैः अदाविशत्तु स्वपवनं सर्वकाममनुत्तमं प्रासाद यत्र पत्नीनां सकर्षाणि च षोडश पत्न्यपदिं प्रोष्य गृहाणुपागतं विलोक्य सञ्जातं पत्न्यः पदिं प्रोष्य गृहाणुपागतं विलोक्य सञ्जातं मनो महोत्सवाः उत्तस्तरारते सहसा आसनाशयात् सहसा आसनाशयात् साहं रतिर्बेडित लोचनान तमात्पदे दृष्टिभिरन्तरात्मना दुरन्तपाप फलिरेपि रेपदिं निरुत्तमप्याश्च पदम्बो नेत्रयोः विलज्जदीनं भृगवर्ग्यवैक्लवात् यद्यप्यसौ पार्श्वगदोरहो कतस्तथाभिः तस्याङ्गुयुगं नवं नवं पदे पदे काविरमेद तत्पदाः चलावितयच्छिन्न जहादि कर्कचित् एवं रवाणं शिदिबार जन्मनम् अक्षहिनिभिः परिवृत्त तेजसां विदाय वैरं स्वसनो यदानलं विदो वदेनो वरदो नितायुधः स एष नरलोके अस्मिन् अवतीर्णः स्पमायय रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यदा उत्तम भाव पिसनामूल बल्गुहास क्रीडावलोकनिगतो मदनो अभियासं सम्मुख्य चापम् अजहात् प्रमोदोत्तमास्ता यस्येन्द्रियं विमोदितं कुहकैर्न शेकुः तमयम् अन्यते लोकः यसङ्गमपि सङ्किनम् आत्मवमुन्येन मर्जं व्यापृण्वाणं यदो बुधः एतदीर्षणमे सस्य प्रकृतिस्थापि तद्गुणैः न युज्यते तदा आत्मस्थैः यदा बुद्धिसदार्शया तम्मेनिदे अबलामूढः स्त्रैणं चाणुव्रतं रहः अप्रमाणविदो वर्तुः ईश्वरं मदयो यदा श्रीमद्भागवते महापुराणे संहितायां प्रथमस्कन्धे नैमिषोपाख्याने श्रीकृष्ण द्वारका प्रवेशो नाम एकादशोऽध्यायः। श्री हरे नमः शर्म शरण नमः गोपिका जीवनस्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय सगल साधुमणि की जय राम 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 கொஞ்சம் இடைவெளி விட்டு படிக்கலாம் ராம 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 श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम
हर हर नम पार्वती पदे हर हर महादेव सिद्धिविनायक स्वामी की जय आंजनेय स्वामी की जय सद्गुरु महाराज की जय சகல சாதுமல்லி की जय அதாவது நம்ம ஏற்கனவே ஸ்ரீமத் பாகவதத்தில் 11வது அத்தியாயத்தோடு பூர்த்தி பண்ணிருக்கோம். முதல் ஸ்கந்தம் 11வது அத்தியாயத்தோடு பூர்த்தி பண்ணியிருக்கோம். இப்போ 12வது அத்தியாயம் ஸ்ரீமத் பாகவதத்தில் பார்க்கலாம். துவாரகா பிரவேசத்தோடு பூர்த்தி பண்ணியிருக்கோம் கிருஷ்ண பரமாத்மா. இப்போ 12வது ஸ்கந்தம் முதல் ஸ்கந்தம் 12வது அத்தியாயம் பார்க்கலாம். अदत्वादशाध्यायः शृणुवाच अश्वत्थाम्न उपसृष्टेन ब्रह्मशिष्णोरतेजसा शृणुवाच अश्वत्थाम्न उपसृष्टेन ब्रह्मशिष्णोरतेजसा उत्तराय हदो गर्भ ईशेन अजीवितपुनः दास्य जन्म महाबुद्धेः कर्माणि च महात्मनः निधनं च यदैवासीत् स प्रयत्य गतवान् यथा तदिदं शोधमिच्छामो वदिदं यदि मन्यसे ब्रूहि न सत्तदा नानं यस्यः ज्ञानमताच्युकः सुदुवाच अभिवदत् धर्मराजः पितृवत् रञ्जयन् प्रजाः निःस्पृहः सर्वगामिभ्यः कृष्णपादब्ज सेवया संवदक्रदवो लोह महिषी भ्रातुरमहि जम्बुद्वीपाधिपत्यं च यशश्च त्रिदिवं कथं किं दे काम स्वरस्पार्ह मुगन्तमनसोत्वजाः आदिचक्रुर्मुदं राज्ञः शुद्धिदस्यं यथेतरे माधुर्कल्पकदो वीरः स तथा मृगनन्दन ततश्च वरुषं कश्चित् दह्यमान अस्ततेजसा अङ्गुष्ठमात्रम् अमलं स्फुरत् पुरडमौलिनम् अभिच्छेदर्शनं श्यामं तडित्वाससमच्युतं श्रीमत्तीर्कचतुर्बाहं तप्तकाञ्चनकुण्डलं शतचक्षं गदापाणिम् आत्मनः सर्वदोदिशं परिभ्रमन्तम् उल्कापां भ्रामयन्तं गदामुहुः हस्ततेजस्वगतया निहारमिव गोपतिः वेदमन्तं सन्निकर्षे पर्यक्षदक्क यत्यसौ विदूय तथामेयात्मा भगवान् धर्मकुप्पविभुः विशदो दशमासस्य तत्रैव अन्तर्तते हरिः तद सर्वगुणोतर्के सानुकूलग्रहोदये जज्ञे वंशधर पाण्डुः भूयः पाण्डुरिवौजसा अस्य प्रियतमना राजा विप्रयदौम्यकृपादिभिः जातकं कारयामास भाषयित्वा च मङ्गलम् हिरण्यं गामह्यं ग्रामान् हस्त्यस्मान् नृपतिर्वरान् प्रातःस्वर्णं च विप्रेभ्यः प्रजातिथ्यस्य तीर्थवित् तमोच ब्राह्मणस्तुष्टा राजानं प्रशयान् विदम् येष ह्यस्मिन् प्रजातन्तौ पूर्णं पौर्वर्षव दैवेन अप्रतिघातेन शुक्रहे संस्थामुपेयुषि राधो वो अनुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान् नाम्ना विष्णुराध इति लोके बृहत्सवाः भविष्यति न सन्देहो महाबाहवदो महान् युधिष्ठिरोवाच अप्येष वंश्यान् राजऋषीन् युधिष्ठिरोवाच अप्येष वंश्यान् राजऋषीन् पुण्यश्लोकान् महात्मनः अनुवर्त्यजास्पविदित्य ससा साधुवादेन भक्तमः ब्राह्मणवचः पार्थ प्रजापिता साक्षात् इक्ष्वाकुरिपमाणवः ब्रह्मण्य सत्यसन्धश्च रामो दार्शतिर्यदा येष दाता शरण्यश्च यदा कौशीनरशिभिः यशोविधनिता स्वानं दौशन्तिरिव यज्वनां दण्डिना अक्रणीर्येष तुल्यश्चार्जुनयोत्वयोः उदास इव दुर्दशः समुद्रैव दुस्तरः बृहेन्द्रैव विक्रान्तो निषेव्य हिमवाणिव यदुक्षरवसुदे वासु सहिष्णुपितराभिव पितामहः समसाम्ये प्रसादिगिरिशोपमः आश्रय सर्वभूतानं यदा देव रमाश्रयः सर्वसद्गुणम् आहात्म्ये येष कृष्णमनुव्रतः तन्तिदेव इवोदारो ययादिरिवधार्मिकः तृतीयबलिसमः कृष्णे प्रह्लाद इव सत्करः आहर्तैषो अस्मवेदानां वृत्तानां पर्युपासकः राजऋषीणां जनयिता शास्त्राचो उत्पदकामिनां निग्रहीता कलिर्येष भुवो धर्मस्य कारणात् दक्षगात् आत्मनो मृत्युं तजोपुत्रोपसर्जितात् प्रवत्स्यत उपसृत्य मुक्तसङ्गपदं हरेः जिज्ञासिता आत्मा यातात्म्यो मुनिर्व्याससुधादसौ यद्वेदं तवगङ्गायां यास्यत् अत्ताकुतोभयम् इदरज्ञ उपादिश्य विप्रः जातककोविदः लब्धावचदयः सर्वे प्रतिजग्मुः स्मगान्मग्रहान् स एष लोके विख्यातः परीक्षितिः यत्प्रभुः कल्पे दृष्टमनित्यायन् परीक्षेत नरेष्टिः स राजपुत्रोपवृते आसो शुक्ल इवोडुपः आवर्यमाणः पितृभिः काष्ठावीर्यव स्वान्वहं यक्षमाण अस्ममेदन ज्ञातिद्रोहो जिहासया राजलप्ततनो तद्यौ अन्यत्र करदण्डयोः तत् अभिप्रेतमालक्ष्य भ्रातरो अच्युतचोदितः धनं प्रहीनमाचक्रुर् उदीच्यां दिशि भूरिशः तेन सम्प्रतिसंभारो धर्मपुत्रो युधिष्ठिरः वाजमेजस्त्रिभिर्भेदो यज्ञः समयजत् हरिम् आहुतो भगवान् याजयित्वा त्यजेन् नृपम् उपासकदिचिन्मासान् सुहृतं प्रियकाम्यया
अधोराज्ञा प्राणुज्ञातः कृष्णाय सह बन्धुभिः ये द्वारपदिं ब्रह्मणे सार्जुनो यदि बिर्वृतः। इति श्रीमद्भागवते महापुराणे परमहंस संहितायां प्रथमस्कन्धे नैमिषोपाख्याने परिषिद्धे जन्मादि उत्कर्षो नाम द्वादशाध्यायः। श्री हरे नमः, श्री हरे नमः, श्री हरे नमः। गोपिका जीवन स्मरण गोविंद गोविंद। जय जानिकांत स्मरण जय जय राम राम। आंजनेय स्वामी की जय। अथ त्रयोदशाध्यायः। सुदोवाच विदुरस्ते त्रयात्रायां मैत्रेयदात्मनो गतिं ज्ञात्वा गातास्तिनपुरं दयावाप्त विवित्सितः यावद कृतपत्प्रष्टान सत्ता कौशारवक्रतः जातिः भक्तिर्गोविन्दे तेभ्यश्चोपररामः तं पन्तमासतं दृष्ट्वा धर्मपुत्रः सखानुजः धृतराष्ट्रो योत्सश्च सोदः सारत्वतप्रदा गान्धारी द्रौपदी ब्राह्मण सुभद्रा चोत्तरा कृपि अन्यश्च जामय पाण्डुर्न्यादय ससुतास्त्रियः प्रत्युजग्मुः प्रहर्षेण प्राणं तन्वै विभागतम् अभिसंगम्य विधिवत् परिष्वंग अभिवादनिः मूच प्रेम पुष्पकं विरहोत्कण्ठ्यगातराः राजा तमहयान् चक्रे कृतासन परिग्रहं तं वक्तवन्तं विश्रान्तं आसीनं सुखमासने प्रश्रया वणदो राजा प्राह देशं च शृण्वताम्। युधिष्ठिरोवाच अविस्मरदनो युष्मत् पक्षच्छाया समेधितान् विवद्गणान् त्रिशाज्ञादिर्मोचिता यत्समातृकाः कया वृत्तावर्तितम वश्चरद्भिः क्षितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेविदानि भूतले भवत्पिता बाहवदाः तीर्थभूता स्वयं विभो तीर्थि कुर्वन्ति तीर्थानि स्वान्दस्तेन गदाप्रदा अविनः सुहृदस्ताद बान्धवा कृष्णदेवताः कृष्णा श्रुता वा यतपः स्वबुद्ध्यां सुगमासदे। इत्युक्त धर्मराजेन सर्वं तत् समवर्तयत् यदा न बोधं क्रमशो विना यदुकुलक्षयं नन्वप्रियं दर्भषकं दृढां स्वयम् उपस्थितं न वेदयत् सकर्णो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालम् अदा वात्सित् सत्कृतो देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अभिप्रदाद्यमा दण्डम यदावत् अककारिषु यावत् तदारसुत्रत्वं सावत् वर्षशतं यमः। युधिष्ठिरो रक्तराज्यो दृष्ट्वा पौत्रं पुरन्दरं भ्रातुभिर्लोकपालाभैः मुदे परयाश्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहय अन्यक्रामत्तभिज्ञातः कालः परमदस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रम् अभाषत राजन् निर्गम्यतां शीघ्रं पश्येदं भयमाहतं प्रतिक्रिया न यस्यः कुतश्चित् कर्हिचित् प्रभो स एव बहवन् कालः सर्वेषां न समागतः येन चैव अभिपन्नो अयं प्राणः प्रियतमैरवि जनसत्यभियुज्येते किमुदान्ये धनादिभिः पितृप्रातृसुहृद्पुत्रः हतास्ते विगतं वयः आत्मा च चरया ग्रस्तः परगेहम् उपाससे अहो महीयसी जन्तोः जीविदाशा यया भवान् भीमा अपवर्जितं पिण्डम् आदत्ते गृहपालवत् अग्निना सृष्टय ततश्च गरो धाराश्च दूषितः हृदं क्षेत्रं धनं देशं तत्तत्ते असुभिः क्रियत् तस्याविधवदेहोऽयं कृपणस्य जिजीविषोः परीति अनिच्छतो जीर्णो जरया वाससीव कदस्वात्तमिमं देहं विरक्तो मुक्तबन्धनः अभिज्ञातगतिर्जह्यात् सभेधीर उदाहृतः यस्वगात् परतो वेह जातनिर्वेद आत्मवान् यदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अदोदीचिम दिशं जातः स्वैरज्ञातगतिर्भवान् इदो अर्वाक्तु प्रायशः कालः वंशं गुणविकर्षणः। एवं राजा विदुरेण अनुजेन प्रज्ञाचक्षुबोधित आजमीडः चत्वा स्वेष स्नेहपाशान् दृढिम्नो यश्चक्राम प्राप्तु सन्दर्शितात्वा पदिं प्रयान्तं सबलस्य पुत्री पदिव्रता चाणु जगाम सात्वी हिमालयोनस्त दण्डप्रहर्ष महनस्मिनामिव सत्संप्रहारः अजातशत्रु कृतमैत्रो हुदाग्निः विप्रन्नत्वा तिलको भूमिरुक्मैः मुखं प्रविष्टो उर्वन्तनाय न चावस्यत् पितरौ स्वबलिं च तत्र सञ्जयमासीनं तत्प्रचत् विक्तमानसः गावल्कणिक्वग्नस्तादो वृत्तिहीनश्च नेत्रयोः अम्ब च हतपुत्रात्त पितृव्यक्वगद सुहृत् अभिमय्यकृतप्रज्ञे हतवन्तः बाध्यया आसं समान समलम गंगायां दुःखितापतत् पितृव्युपरदे पाण्डौ सर्वान्न सुहृतशिशून् हरक्षतां व्यसनतः पितृव्यक्वगदापितः सोदोवाच कृपया स्नेहवैक्लव्यात् सोद विरहकर्षितः आत्मस्वरम् अचक्षाणो न प्रत्याह अधिपीडितः विमृजाश्रुणे पाणिभ्यां विष्टप्यात्मनमात्मना अजातशत्रुं प्रत्युचे ब्रवोः पादौ अनुस्मरन्
संजीवाच नाह वेद व्यवसितम पितृभः कुलरन्तन कान्दाद्या वा महाबाहो मुषितो अस्मि महात्मभिः अदा जगाम भगवान् नारदः स्वतुम्बुरुः प्रत्युत्थाय अभिवात्याः सानुजो अप्यर्चयन्निव इति श्रुवाच नाहं वेद कदिं पित्रोः भगवन् क्व कदापितः हम बापा हतपुत्रार्थ क्व कदाच तपस्विनी कर्णधार इवा बारे भगवान् पारदर्शकः अदा बभाषे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचोराचन यदीश्वर वशं जगत् लोकसपाला यस्येमहे वहन्ति बलिमीषिदुः स्वसंयुनक्ति बोधाने सयेप वियुनक्ति च यदा कावो नसिप्रोदाः तन्त्यां बत्तः स्वतामभिः वाक्तन्त्यां नामविर्बत्तः वहन्ति बलिमीषिदुः यदा क्रीडोपस्कराणां संयोगपिकमाभिः इच्छया क्रीडुः स्यादं तदेव ईशेच्छया दृढां यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयम् सर्वदन्न हि शोच्यास्ते स्नेहदन्यत्र मोहजात् तस्मज्जह्यङ्कवैक्लव्यम् अज्ञानकृतमात्मनः कदम त्वनाद कृपण वर्तेरंस्तच्च मां विना कालघर्म गुणादीनो देहोऽयं पाञ्चभौतिकः कदमन्यस्तु गोवायत् सद्भग्रस्तो यदा परम् अहस्तानि सहस्तानम् अपतानि चतुष्पदां फाल्गुनि तत्र महदां जीवो जीवस्य जीवनं तदिदं भगवान् राजन्येक आत्मनां सदृक् अन्तरानन्तरो बाधे पश्य तमायुयोरदा सोऽयमत्य महाराजः भगवान् बोधपावनः कालरूप अवतीर्णो अस्याम् अपावाय स्वरत्पुषां निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्योऽयम् अपेक्षत्वं भवेत् यावदेश्वरः धृतराष्ट्रसह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवद ऋषीणाम् आश्रमं गतः शोधभिः शब्दभिर्या वै स्वर्तुनि शब्दता व्यदात् शब्दानां प्रीतिः शब्दस्रोतः प्रचक्षते स्नात्पानश्रवणं तस्मिन् हुत्वा चाक्निन् जटाविधिः अपक्षोपशान्तात्मस आस्ते विगदैशनः यदा सनोजितस्वसः प्रत्याहृत षडीन्द्रियः हरिपापणया त्वस्त रजसत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञ प्रविलाप्यतं ब्रह्मण्यात्मानम् आदरेः घटाम्बरं विवाम्बरे तस्तमाय गुणो दुर्को निरुद्धकर्णाशयः निवर्तिताखिलाहार आस्ते स्थाणरिवाचलः अस्यान्तरायो मयिवाभो संन्यस्त अखिल कर्मणः सवा अद्यतनात् राजन्न परदः पंचमे अहनि कलेवरं हास्यति स्वं तस्य भस्मी भविष्यति दह्यमाण अग्निविर्देः पत्युः पत्नी सहोडजे बहिस्थितः पतिं सात्वे तमग्निमनुपेक्ष्यति विदुरस्तो तदाश्चर्यं निशाम्य उल्लन्तन अश्वशोकयुतस्तस्मात् गन्धतीर्थनिषेपकः एतत्त्वा आदारुहत् स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा अजहाच्युचः श्री हरे नमः श्री हरे नमः श्री हरे नमः जीवनस्मरण गोविंद गोविंद अथ चतुर्दशोऽध्यायः सुदुवाच संप्रस्थिते द्वारकायां जिष्णुबन्धुतदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विशेषितं यदिदा कदिशन्मासाः तदा नायात् ततो अर्जुनः तदर्शगौररूपाणि निमित्तानि कुरुत्वः कालस्य गतिं रौद्रां विवर्यस्तत्तुधर्मिणः पापयसिं नृणां वार्तां क्रोधलोभान्तर्दात्मनां जग्मप्रायं व्यवहृतं शाट्यमिश्रं च सौहृदं पितृमातृसुहृत्प्रातृ दम्पतीनां च कल्कनं निमित्तान् अत्यरिष्टानि काले त्वनुगते नृणां प्लवत्यधर्मप्रकृतिं दृष्ट्वा वाचानुजं नृपः युधिष्ठिरोवाच सम्प्रेषितद्वारकायां जिष्णुर्बन्धुततृक्षया ज्ञातं च पुण्यश्लोकस्य कृष्णस्य च विशेषितं कदा शब्दाधुनामासा भीमसेन दबाणुजः नायादि कस्य वा हेतुः नाहं वेदितमञ्जसा अभिदेवर्षिणा आदिष्टः स कालो अयम् उपस्थितः यदा आत्मनो अङ्गमाक्रीडं भगवान् उत्सुक्षति यस्मान्न सम्बुधराजन् दाराभ्राणाकुलं प्रजाः आसन् सपत्नविजयो लोकश्च यदनुग्रहात् पश्यत्पादान् नरव्याक्र दिव्यान् बहुमान् सदैहिकान् दारुणान् संसदो अधुरात् भयं नो बुद्धिमोहनम् पूर्वक्षबाहवो मह्यमस्फुरन्त्यङ्ग पुनः पुनः वेपदश्चापि हृदये आराधास्यन्ति विप्रियम् शिवैषोत्यन्तम् आदित्यम् अभि रौत्यनलानां मामङ्गसारमेयो अयम् अभिरेपत्यभिरुवत् हस्तो कुर्वन्ति मां सव्यं दक्षिणं पशुपापरे वाहं च पुरुषव्याप्रलक्षये द्रुतो मम
वृत्तिदोद खबोदाय मूलकः कंपयन् मनः प्रत्युलकश्च गुक्फाणैर् अनित्रौ शून्यमिच्छतः धूम्रादिश परितयः कंपते बहु सहस्रभिः निर्गातश्च महांस्ताद सागं च स्तनयत्नुभिः वायुर्वादि करस्पर्शो राजसा वशिजं स्तमः अशुकवशन्ति जलदः बीभत्समिव सर्वतः सूर्यं हतप्रभं पश्य गृहमत्तं यदो दिवि स्वसङ्कुलैर्बोधखण्डज्वलिते इव रोदसी अत्युन्नतश्च ऋषिभिदः सरांसिच्च मनांसिच्च न ज्वलत्यग्निराज्यनः कालो अयं किं विधास्यति न पिबन्ति स्तनं वत्स न दुह्यन्ति च मातरः रुदन्ति अश्रुमुखा गावो न कृष्यन्ति वृषभा व्रजे दैवदानि रुदन्ति इव स्तुत्यन्ति शुच्चलन्ति च इमे जनपदा ग्रामपुरोद्यानखराश्रमः भ्रष्टश्रयो निरानन्तः किमकं दर्शयन्ति नः मन्ये एतृमहोत्पादे नूनं भगवतपतिः अनन्यपुरुषश्रीभिः हीन भूर्हदसौभगाः यदि चिन्तयदस्तस्य दृष्टारिष्टेन चेतसा राक्तः प्रत्यागमत् ब्रह्मण यदुपर्यः कवित्वचः तं पादयो निबदितं यदा पूर्वमातुरम् अधो वदनम् अभ्यन्तुं सुजन्तं नयनाब्जयोः विलोक्योत्तभिघ्नहृदयो विच्छायामनुजं नृपः पृच्छति स्म सुहृत्सोन्मध्ये संस्मरन् नारदेरिदम् विदुषोवाच कश्चित् आनत्तपुर्यां नः स्वजना सुगमासते मधुभोजत असात्कारक सात्वता अंतक कृष्णयः सूरमादामः कश्चित् सस्त्यास्ते वादमार्षः माधुरसाणुज कश्चित् कुशल्याणकतन्तुभिः शब्दस्वसार तत्पत्न्यः माधुरान्यः सखात्मजः आसीदे षष्ठुषा क्षेमं देवहि प्रमुखः स्वयं कच्चित् राजा आहुको राज्यवत्य असद्पुत्र अस्य चाणुजः हृदिक ससुदो अक्रूरो जयन्त गतसारणाः आसदे कुशलं कश्चित्ये च शत्रुजितादयः कश्चिदात्य सुगं स राम भगवान् सत्पदं प्रभुः प्रत्यम्न सर्ववृष्टीनां सुगमास्ते महारथः गम्भीररयो अनिरुद्धो वर्तते भगवानुद सुषेणश्चारुदेष्णश्च साम्बो जाम्बोपति सुतः अन्यश्च काष्ठप्रवरः सपुत्र दृषभातयः तदेवाणुचरः सौरेः शुद्धदेव उत्तवादयः सुरन्तनन्तशिष्यन्या ये चान्ये सात्वदर्शवः अभिस्वस्त्यासते सर्वे रामकृष्णापूजाश्रयाः अभिस्मरन्ति कुशलम् अस्माकं भक्तसौहृदः भगवान् अपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां सुखमास्ते सुहृत्प्रदः मंगलाय च लोहनम क्षेमाय च भवाय च अस्ति यदुगुला बोधौ आद्यो अनन्तसग पुमान् यद्बाहुदण्डगुप्तायां स्वपुर्यां यदवो अर्चिताः क्रीडन्ति परमानन्तं महापौरुषिका इव यत्पादशुश्रूषण मुख्यकर्मणा सत्यादियो त्वयष्ट सहस्रयोषितः यजत संख्ये त्रिदशंस्तथा शिशोः हरन्ति वज्रायुध वल्लभोचिताः यद्बाहुदण्डाप्युतयान् जीविनो यदुप्रवीरां शहुदोपया बहुः अधिक्रमन्त्याङ्घ्रिभिराहुर्दाम बलात् सभं सुधर्मं सरसत्तमोचितां कच्चित्तनामयं ताद भ्रष्टतेजा विभासिनि मे अळुत्तमाण अवज्ञातः किंबाताद चिरोषितः कश्चिन्नाभिहतो अपापिः शब्दादिभिरमङ्गलैः न तत्तमुक्तमत्तिभ्यः आशया यत्प्रतिष्ठितं कश्चित् ब्राह्मणं बालं गाम्वृत्तं रोहिणं स्त्रियं शरणवस्तुदं सत्वं नात्यक्षिः शरणप्रदः कश्चित् नाहम अहम्यां ग्राम्यां वा सत्कृतां स्त्रियं पराजितवाद भवन्नोत्तमैर्नासमिः पदी अभिस्वित्पर्यपुङ्कास्त्वं संभोज्यान् वृत्तबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान् यतक्षमं कश्चित् प्रेष्ठतमेनाद हृदयेन आत्मबन्धुना शून्यस्मि रहितो नित्यं मन्यसे दे अन्यथा न रुक्के श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरण गोविन्द गोविन्द अथ पंचदशोऽध्यायः सुदुवाच இப்போ அர்ஜுனுடைய புலம்பல் இதுல மகாபாரத சாரம் அடங்கியிருக்கு அப்படின்னு பார்க்கலாம். அது பஞ்சதசோத்தியாய சுதவாச்ச ஏவம் कृष्णो भ्रात्रा राज्ञा आविकल्पितः नानासङ्गास्पदं रूपं कृष्णविश्लेषकर्षितः सुखे शोकेन सुष्यत्पतन् हृत्सरोजो हतप्रभः विभुं तमेव अनुध्यायन् अशक्नोत् प्रतिभाषितं कृच्छ्रेण संस्थप्य सुच पाणिना अमृज्य नेत्रयोः परोक्षेण समुद्नत् प्रणय औत्कण्ठ्यगातरः सख्यं मैत्रीं सौहृदं च सारथ्यादृश संस्मरन् नृपम् अकर्जमित्याह
बाष्पगद्गदया गिरा अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे अपहृतं तेजो देव विस्मापनं महत्। यस्य क्षणवियोगेन लोहो हि अप्रियदर्शनः उक्तेन रहितो ह्येषमृतकः पृच्छते यदा यत्संशया द्रुपदकेकमुपागतानां राज्ञां स्वयं वरमुखे स्मरदुर्मदानां तेजो हृदं खलु मया विहतश्च मत्स्यः सञ्जिकृतेन धनुषादिगता च कृष्ण यत्सन्निधावहमु काण्डमाग्नये अदामिन्द्रं च अमरगणं तरसा विजित्य लब्धा सभामयकृतात्पुत यत्सन्निधावहमु गाण्डवाग्नये अदामिन्द्रं च सामरगणं तरसा विचित्य लब्धा सभामयकृतात्पुत शिल्पमाय जिज्ञाहरन् नृपतयो बलिमत्परेदे यद्देजसन्नृपशिरो अङ्घ्रि महान् महार्ते अहजानिजस्तव गतायुध सत्त्ववीर्यः तेन हृद प्रमदनाद महाय भूप यन्मोचितस्ततनयन् बलिमत्परेदे पत्न्यस्तव अधिमख क्लुप्त महाभिषेक श्लाघिष्टचारु खबरं किरविः सभायां स्पष्टमिहिरि पदयोः पतिताश्रुमुख्या यस्तस्त्रियो अकृतः हदेश विमुक्तकेशाः यस्तत् स्त्रियो अकृत हदेश विमुक्तकेशः यो नो जुगोपवनमेत्य तुरन्तकृच्छात् दुर्वासुस हरिरचितात् आयुधाक्रबुक्यः साहान् अशिष्टम् उपयुज्य यदस्त्रिलोकिं तृप्तमंस्त सरले बलिमग्नसङ्गः यद्देशसात भगवान् युधिशोलपाणि भृष्माविदः स गिरिजो अस्त्रमदान् निजं मे अन्येऽपि चाहममनैव फले बलेन प्राप्तो महेन्द्रपवने महदासनात्तम् तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणमरादिवदाय देवाः सेन्द्राश्रिता यदनुपावितमाजवीडदेनाहमत्यमुषितः पुरुषेण पुम्ना यद्बान्धवकुलगुरुबलाप्तिम अनन्तभारम् एकोरदिने ततरे अहमदार्य सत्त्वम् प्रत्याहृदं बहुदलं च मया परेशं तेजास्पदमणिमयं च हृदं शिरोप्यः यो भीष्मकर्ण गुरुशल्य चमुष्पदप्र राजन्यवर्ज्य रथमण्डलमण्डितासु अक्वचरमं विभोः रथयोधबाणाम् रथयोधबाणम् आयुर्मणं सिच्चदृशा सह ओजहार्चत् यद्दोषमा प्रणिहितं पूर्वभीष्मकर्ण नप्तृत्रिहत्त शरसैन्दव बाह्लिकात्यैः अस्त्र नमोघम हिमानि निरूपितानि नो बस्पशुर्जु हरिदासं विवासुराणि सौत्यव्रतः कुमुदिना आत्मद ईश्वरो मे यत्पादपद्ममपवाय भजन्ति भव्याः मां शान्तवाहमर्यो रजनो भविष्टं न प्राहरन् यदनुभावनिरस्तचित्तः धर्मनिधरुचिरस्मित शोभितानि हे पार्थ हे अर्जुन सखे गुरुनन्तनेदि संजल्पितानि नरदेव हृदय स्पृशानि स्मर्तुल्लुडन्ति हृदयं मम मातपस्य सय्यासनाडन विकत्तन भोजनादिषु ऐक्यात्मयस्य रुदवाणीति प्रलप्तः सख्यो सखे विपितृवद्दनयस्य सर्वं सहे महान् महितया कुमुदेरहं मे सोऽहं ध्रुवेन्द्र रहित पुरुषोत्तमेन सख्य प्रियेण सुहृदा हृदयेन शून्यः आत्मञ्जुरुक्रम परिक्रम अंगरक्षन् ओभिरसद्भिरबलेवन् विनिर्जितोऽस्मि तत्त्वैधनस्त यशव सरदो हयास्ते सोऽहं रदि नृपतयो यद आणमन्ति सर्वं क्षणेन तद्अभूत् असदीश रिक्तं भस्मन् हुदम कुहकरात्तमिवोक्तमूष्याम् राजस्तया अभिपृष्टानं सुहृतं न सुहृत्पुरे विप्रसाम विभूडानं निक्तदा मुष्टिभिर्मितः वारणं मधुरां वित्वा मधुर्मध्यत चेतसाम् अजानताम् इवो अन्योन्यं छदु पञ्चावशेषिताः प्रायेण इदत्तु भगवत ईश्वरस्य विशेषितं मिदो निक्तन्ति भूतानि हि भावयन्ति च यन्मितः चलोकसां जले यत्पन्न महान्तो अदन्त्यनीयसः दुर्बलान् बलिनो राजन् महान्तो बलिनो मुतः एवं बलिष्ठ यदुभिः महद्भिरितरान् विभुः यदुन् यदिभिरन्योन्यं भूभारण संजहारः देशकालत्वयुक्तानि हि हृत्ताभोभ समानि च हरन्ते समस्मरत चित्तं गोविन्दाभिहितानि मे सोदवाच एवं चिन्तयतो विष्णोः कृष्णपाद सरोरुहं सौहर्तेन अधिकारेण शान्ता आसीत् विमलामतिः वासुदेवाङ्घ्रि अनुध्यान परिभ्रम्यतरं हसा भक्त्या निर्मदिदाशेष कषाय दिशुना अर्जुनः इदं भगवता ज्ञातं यत्तत् सङ्क्राममुत्तनि कालकर्म तमोरुत्तं पुनरत्यकमत् विभुः यशोगो ब्रह्म संपत्त्या संजन्नत्वेद संशयः येन प्रकृति नैपुण्यात् अलिङ्गत्वात् असम्भवः विषम्य भगवन्मार्गम संस्थं यदुकुलस्य च
स्वपदाय मदिं चक्रे निवृतात्माय युधिष्ठिरः प्रदाप्यानुसृत्य धनञ्जयोदितं नासं यदनं भगवद्गतिं च ताम् एकान्तभक्त्या भगवत्यदोक्षते निवेशितात्मा परराम संसदेः यया हरत् भवभारं तां दलं वजः वजः कंडकं कंडके नैव त्वयं चापि शिधुः समं यदा मत्स्यादिरूपणिः तत्ते जह्याति यदा नरः भवभारशविदो येन जहौ तश्च कलेवरम् यदा मुहुन्त भगवान् इमां महिम जहौ स्मदन् वा श्रवणीय सत्कथः तदा हरेव अप्रतिबुद्धचेतसाम् अधर्महेतुः कलिरन्वर्तते युधिष्ठिरः तत्परिसर्पणं बुधः पुरेश्च राष्ट्रस्य गृहे तदात्मनि विभाव्य लोभान्तर्जिह्म हिंसनात् अधर्मचक्रं गमनाय पर्यदत् विभाव्य लोभान्तर्जिह्म हिंसनात् अधर्मचक्रं गमनाय पर्यदत् स्वराट् पौत्रं गणेनम् आत्मनः सुसमं गणेः दोयनिव्या पदिं भूमेः अप्यषिञ्चत् प्रजाह्वये मधुरायं तदा वज्रं स्वरसेन पदिं ततः प्राजापत्यं निरूप्यष्टिम् अग्निन् अविभत् ईश्वरः सृज्य तत्र तत्सर्वं दुःखोलवलयादिकं निर्ममो निरहङ्कारः सञ्जन्य शेषपन्तरः वाचं जहापमनसि तत्प्राणयितरेच्छदं नृत्यावपानं सोत्सर्गं तं पञ्चत्वे ह्यजो हवित् त्रेत्वे हुत्पादपञ्चत्वं तच्चैकत्वे हजिहोन्मुनिः सर्वात्मा सर्वम् आत्मन् अजुहवित् ब्रह्मण्यात्मानम् अव्यये चेरवासा निराहारो भक्तवांग मुक्तमुत्तजः दर्शयनात्मनः रूपं चडन्मत्त पिशाचवत् अनवेक्षमाणो नरकात् अशुन्वन्न बधिरो यदा फोदिचं प्रविवेशासां कदा पूर्वं महात्मभिः हृदि ब्रह्म परं ध्यायन् आवर्तेद यदो गतः सर्वे तमण निर्जग्मुः भ्रातरः कृतनिश्चयः हरिणा अधर्ममित्रेण दृष्ट्वा स्पृष्टः प्रजाभुवि देहसाधिकृत सर्वार्थ ज्ञात्वा आत्यन्तिकमात्मनः मनसा धारयमासुः वैकुण्ठचरणाम्बुजं तद्ध्यानोत्तृक्तया भक्त्या विशुद्धदर्शना परे तस्मिन् नारायणपदे एकान्तमदयो गतिम् अभवद्दुरभावं ते आसद्भिर्विषयात्मभिः विदुध कल्माशस्थाने विरजेनात्मनैव हि विदुर विपरीत्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्पक्षयं ययो द्रौपदिशे तथा आज्ञाय पदिनाम् अणवेक्षतां वासुदेवे भगवती एकान्तमतिरावतम् यशत्तयेदेत् भगवत्प्रयाणं पाण्डवसुतानां विधि सम्प्रयाणं शृणोत्यलं स्वस्तेनम पवित्रं लब्ध्वा हरो भक्तिमुपैति सिद्धिं श्रीहरे नमः शर्म शरणं नमः गोपिकार्जुन स्मरण गोविन्द गोविन्द अथ षोडशोऽध्यायः सुदुवाच तदा परीक्षित त्वजवर्य शिक्षया महिं महापाकवद शशासः यदा हि सूक्ष्मसुत्याम् अभिजात गोपितः समादिशन् विप्र महत्गुणस्तदा स उत्तरस्य तनयाम् उपयेम इरावदिं जनमे चयादिं चतुरस्तास्याम् उत्पादयत् सुदान् आजहारास्त्वमेतं स्त्रीन् गङ्गायां परिदक्षिणान् सारत्वतं कुरुं कृत्वा देव यत्राक्षिकोचरः निजग्राह ओजसा वीरः कलिं दिक्पचये क्वचित् नृपलिङ्गतरं सूत्रं क्रान्तं गोमिथिलं तथा शृणुवाच कस्य हेतु निजग्राह कलिं दिक्पचये नृपः हृदेव चक्ष्णदृक् उसोद्रग असौ गां यः पदा हनत् तत्कथ्यता महाभाग यदि कृष्ण कदाश्रयम् अधवास्य पदां भोजम् अहरन्तलिहां सदां किमन्यरसतालाभे आयुषो असद्व्ययः श्रुत्रायुषं नृणामङ्ग मर्त्याणां मृतमुच्यताम् इहोपहोत भगवान् मृत्युः सामित्रकर्मणि न कश्चन म्रियते तावत् यावदास्तैहान्तकः एतदर्थं हि भगवान् आहूतः परमशिविः अहो नृलोके पर्येदः हरिलीलामृतं वचः मंदस्य मंदप्रज्ञस्य वयं मंदायुषश्च विः नेत्रया हरियते नक्तं दिवाच वृत्तकर्मभिः सुदुवाच यदा परीक्षित कुरुचाङ्गले अशृणोत् कलिं प्रविष्टं निजचक्रवर्तिते विसंज्ञ वार्तम् अनतिप्रियां ततः सरासनं संयुग शौण्डिरादते स्वलङ्कृतं श्यामदुरङ्गयोजितं रथं मृगेन्द्रध्वज आश्रित पुरात् रथं मृगेन्द्रध्वजम् आश्रित पुरात् रुदरथास्पत्विपपत्तियुक्तया स्वसेनया दिग्विजयाय निर्गतः पात्रास्वं केतुमालं च भारतं चोत्तरान् कुरुन् किंपुरुषादीनि वर्षाणि विजित्य जगृहे बलिं तत्र तत्र वशुन्बाणः स्वपूर्वेश महात्मनां रहीयमाणं च यशः कृष्णमाहात्म्यसूचकम् आत्मानं च परित्रादम् अस्वत्थाम्ना अस्त्रतेजसः स्नेहं च विष्णुपात्राणं देशं भक्तिं च केशवे देव्य परमसन्तुष्टः प्रीतिर्जुम्बितलोचनः
महादरणानि वासंसि तदोद्धारण महामणः सारथ्य पार्षद सेवन सख्य दौत्य वीरासन अनुगमन स्तवन प्रणामान्य स्निग्धेषु पाण्डुषु जगत् प्रणतिं च विष्णुर्भक्तिं करोति नृपतिश्चरणारविन्दे तस्य वर्तमानस्य पूर्वेश मृत्युमन्वहम् नादिदूरे कुलकिलाश्चर्यं यदासीत् तन्निबोध मे धर्मपदेहेन चरणविच्चायाम् उपलभ्यतगां प्रत्यति स्मार्शवतनां विभत्सामिव मातरम् धर्मोवाच कश्चित् भद्रे अनामयम् आत्मनस्ते इच्छायासि म्लाय देशन्मुखेन आलक्ष्ये भवतीम् अन्तरातिं दूरे गन्तुं शोचसि कश्चनाम्ब पादन्यूनं शोचसि मैकपादम् आत्मनं वा वृषणैर्भोक्ष्यमाणम् अहो सुरादीन् हृदयज्ञवाहन प्रजापुत स्मिन् भगवत्यपश्यति आरक्षमाणः स्त्रिय ऊर्वे बालान् शोचस्यतो पुरुषादिर्यवार्तान् वाचं देवीं ब्रह्मकुले कुकर्मणि अब्रह्मण्ये राजकुले कुलक्रियान् किं शत्रुबन्धु खलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि इतस्ततो वासनपानवास स्नानव्यवायोन्मुख जीवलोकम् यत्माम्बुदे पुरि परापदार कृतापदारस्य हरे दरिद्रे अन्तर्हतश्च स्मरति विशिष्टकर्माणि निर्वाण विलम्बितानि इदं मम चक्ष्पदापादिमूलं वसुन्धरे येन विकर्षितासि हालेन वादे बलिनं बलियसा सुराचितं किं हृदमम्ब सौभगं धरनिवाच भवान् हि देव तत्सर्वं यद्मां धर्माणु पृच्छसि चतुर्भिर्वर्तसे येन पादेर्लोकसुखावहैः सत्यं शौचं दया शान्तिः त्यागसन्तोष आर्जवं समोतमस्तव साम्यं तिदिक्षोपरदिक्षुदम् ज्ञानविरक्तिरैश्वर्यं शौर्यं तेजो बलं श्रुतिः स्वातन्त्र्यं कौशलं कान्तिः स्थैर्यं मार्तव्यम् एव च स्थैर्यं कान्तिः धैर्यं मार्तव्यम् एव च प्राकल्प्यं प्रश्रयशीलं सह ओजो बलं भगः गाम्भीर्यं स्थैर्यम् आस्तिक्यं कीर्तिमान् अनहङ्कृतिः एते चान्यच्च भगवन् नित्या यत्र महागुणः प्रात्यमहत्वमेच्छद्भिः न वियन्ति स्म कर्यचित् तेनाहं गुणपात्रेण श्रीनिवासेन सम्प्रतं शोचामि रहितं लोकं पाप्पण खलिनेक्षितम् आत्मानं चाणु शोचामि भवन्तं चामरोत्तमं देवान् पितॄन् ऋषीन् साधून् सर्वं वर्णांस्तथा आश्रमान् ब्रह्मादयो बहुदितं यत्तपाङ्गमोक्ष कामस्तवः समचरन् भगवत्प्रपन्नः साक्षी स्ववासम् अरविन्दवनं विहाय यत्पादसौभगमलं भजते अनुरक्ता तस्याहम् अब्जकुलिशाङ्कुशकेतुकेतैः श्रीमत्पदेर्भगवतः समलं कृताङ्गी त्रीनत्यरोच उपलभ्य ततोऽपि बुद्धिं लोहन् समां दर्शयत् उत्स्मयतिं ततन्ते यो वै ममादिपरम् आसुरवंशराज्ञाम् अक्षहिनी सदम् अवानुतत् आत्मतन्त्रः तां दुस्तमूनं पदमात्मनि पौरुषेण संवादयन् यदुषु रम्यम् अपिप्रदङ्गम् कावा सखेद विरहम पुरुषोत्तमस्य प्रेम अवलोकरुचिरस्मित बल्कुजल्पैः स्थैर्यं समानं महरन् मधुमानि नीलम रोमोत्सवो मम यतं गृहे पिटङ्कितायाः तयोर्येवं कथयतुः पृथिवी धर्मयोस्ततः परीक्षन्नाम राजर्षि प्राप्तः प्राचीं सरस्वतीं श्रीहरे नमः शर्मिष्ठरे नमः गोपिकार्चमनस्मरणं गोविन्द गोविन्द आदसप्तदशोऽध्यायः सोदवाच तत्र गोमेन्द्रं राजा हन्यमाणम् अनाथवत् दण्डहस्तं च वृषलं तदृशे नृपलाञ्छनं वृषं मृणालतबलं मह्यन्तमिव बिभ्यतं वेपमानं पदैकेन सीतन्तं सूत्रधारितं कां च धर्मदुःखां तेनं वृषं सूत्रपदाहतां विवत्सं शास्त्रपदनं श्यामं व्यवसमिच्छतिम् अप्रचदमारूढः कातस्परपरिच्छितं मेघगम्भीरया वाचा समारोपितकर्मकः हस्तमच्चरणे लोके बलात्यांश्च बलान् बलि नरदेवासि वेषणः नडवत्कर्मणात्मजः यस्त्वं कृष्णे कदे दूरम सह खण्डीवदन्वना शौच अस्य शौचान् रहसि प्रहरन् वदमर्हसि त्वं वा मृणालधवलः पादन्यूनः पदाचरन् रसरूपेण किं कश्चित् देवानः परिकेदयन् न जातु पौरवेन्द्राणां दोदण्ड परिरम्भिते भूतले अनुपदन्त्यस्मिन् विनादे प्राणिनां शुचः मा सौरभेय अनुशुचो व्येदो दे वृषणात् भयम् मारोदिरम्ब भद्रं ते कलानां मयि शास्त्री यस्य राष्ट्रे प्रजा सर्वास्त्रस्यन्ते साध्य साधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्बहो गतिः एष रक्तं परो धर्मख्यातानाम् अर्थनिग्रहः आदियेन वदिष्यामि बोधद्रोहम् असत्तमम् वावृश्चित् तव पादं स्त्रीन् सौरभेय सदुष्पद
माभुवस्मातृषा राष्ट्रे राज्ञं कृष्णाणवर्तिनम् आख्याहि वृषभत्रम्बः साधुनम् अकृताकसाम् आत्मवैरप्यगत्तारं पार्थानं कीर्तिदूषणं जनो अनागस्त्यहं पुजञ्चन सर्वदा अस्यच्च मद्भयं साधनमत्रमेव स्यात् असाधुतमणे कृते अनागस्त्यः भूतेषु य आगस्कृन्निरङ्कुशः आहर्तास्मि भुजं साक्षात् अमर्त्यास्मि साङ्गतम् अमर्त्यस्यापि साङ्गतं राक्तो हि परमो धर्मः स्वधर्मस्थाणुपालनं सासुधन्यान् यदा शास्त्रम् अनापत्यो उत्पदानि धर्मवाच एतत् पाण्डवे ज्ञानम युक्तमार्तापयं वचः येषां गुणगणैः कृष्णो दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि यतः स्युः पुरुषश्च पुरुषं तं जानीम वाक्यभेदविमोहितः केचिद्विकल्पवसन आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावम् अपरे प्रभम् अप्रतज्ञात् अनित्ये स्यात् इति केषु अपि निश्चयः अत्राणरूपं राजर्षि विमृशस्व मनीषया सुदुवाच एवं धर्मे प्रवदति स सम्राट् ध्वजसत्तम समाहितेन मनसा विगेतः पर्यषष्टदम् राजोवाच धर्मं प्रविशि धर्मज्ञ धर्मासि वृषरूपतृक् यत्र धर्म राजोवाच धर्मं प्रविशि धर्मज्ञ धर्मासि वृषरूपतृक् यद्धर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं बदिरगोचर चेद स्वपचश्चाभिः बोधानमिति निश्चयः तव शौचं दया सत्यमिति पातः कृते कृतः अधर्मं शस्त्रयो भग्नः स्मयसङ्गमतेस्तव इदानीं धर्मपादस्ते सत्यं निर्वर्तयेत्यतः न जकृक्षद्य अधर्म अयम् आन्ध्रदेन इति तक्कलिः इयं च भूर्भगवदा तं जकृक्षद्य अधर्मो अयम् आन्ध्रदेन इति तः कलिः इयं च भूर्भगवदा न्यासितोरुपराक्सदि श्रीमद्भ्यस्य तत्पदन्यासः सर्वतः कृतकौतुक शोचतर्षुकला सात्वे दुर्भगो वोचितातुना अब्रह्मण्यान् नृपः व्याजा सूत्रा भक्ष्यन्ति मामिति इति धर्मम् अहिंसैवः सात्विकत्वा महारथः यशादमाददेकर्कम कलये अधर्महेतवे तं जिघंसम् अभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं सरसा समघात् भयविह्वलः पतितं पादयोर्भिरः कृपया दीनवत्सलः सर्वजन अवधिश्लोक्य आह चेदं हसन्निव राजोवाच नदे कुडाकेश यशोधरणं पत्राञ्जलिर्वे भयमस्ति किञ्चित् न वर्तदैव्यं भवदा कदञ्चन क्षेत्रे मदीयत्वम् अधर्मबन्धुः त्वामर्तमानं नरदेव देहेषु अनुप्रवृत्त अयम् अधर्मभोगः अवन्द्रुतं चौर्यमणार्यमम्भो ज्येष्ठश्च माया कलहश्चिदम्बः न वर्तितव्यं तत् अधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मवर्ति यत्र यजन्ति यज्ञैः यज्ञेश्वरयज्ञ विधानविज्ञाः यस्मिन् हरिर्भगवान् युज्यमान युज्यामूर्तिर्यजतां सं तनोति कामणमोहन सरजङ्गमाणम् अन्तर्बहिर्वायुरिवैश्यसात्मा सुदुवाच परीक्षित एवम् आदिष्टः स कलिर्जातवे बुधः तमुत्यदासि दण्डवाणिं विभोत्यतम् हरिर्वाच यत्र क्वशनवत्स्यामिः सार्वभौम तवाक्यः लक्षयेत तत्राभिः त्वामात्येषु सरासनं तन्मे धर्मप्रदं श्रेष्ठस्थानं निर्देशमर्हसि यत्रैव यदा वेदो वत्स्य आदिष्टंस्ते अनुशासनं सुदुवाच अप्यतितस्तदा तस्मै स्थानानि कलये तदो च्योतं पाणं स्त्रियस्वर्ण यत्र अधर्म चतुर्विधः पुनश्च यचमाणाय जातरूपम् अदत् प्रभुः तदन्तृतं मदं कामं रजो वैरं च पञ्चमम् अमुनि पंचस्थानानि ह्यधर्म प्रभव कलिः औतरेयेन तत्तानि न्यवसत् तन्निदेशकृत् अधीतानि न से वेद बुभुष पुरुष क्वचित् विशेषदो धर्मशीलो राजलोहपतिर्गुरुः वृषस्य नष्टं स्त्रीन् पादान् दभशौचं दयामिति प्रतिसन्दत आस्वास्य महिं च समवर्तयत् स एष एतस्यत्यास्त आसनं पार्थिवोचितम् इदा महे नोपन्यस्तम् राज्ञारण्यं विवक्षितः आस्ते अधुना स राजर्षि गौरवेन्द्र श्रियोल्लसन् अजाह्वये महाभागश्चक्रवर्ती बृहत्श्रवाः इत्थं बोधानुभाव अयम् अभिमन्युसुतो नृपः यस्य पालयदक्षोणिं गेयं सत्राय दीक्षिताः श्रीहरे नमः शरणमः गोपिका जीवनस्मरण गोविन्द गोविन्द अदाष्टादशोऽध्यायः सुदुवाच यो वै द्रोण्यास्त्र विपृष्टो न मातृतरे मृतः अनुग्रहात् भगवतः कृष्णस्य अद्भुतकर्मणः ब्रह्मकोपत्ति तत्यस्तुः तक्षकात् प्राणविप्लवात् न सम्मोहोरुभयात् भगवत्यर्पिताशयः उत्सृज्य सर्वदा संगम विज्ञात अजित संस्थितिः वैयासिकेर्जहो शिष्यो गङ्गायां स्वं कलेवरं न उत्तमश्लोकवार्तानं जषतं तत्कथामृतं
स्यात् संभ्रम अंतकाले अभिः स्मरदं तत्पदाम्बुजं तावत् कलयन्न प्रभवेत् प्रविष्ट अभिः सर्वतः यावदेशो मनुर्व्यः महानुर्व्याम् आभिमन्यव एगराट् यस्मिन् अहनि यस्येव भगवान् उत्ससर्जगां तदैव ह्य अनुवृत्त असौ आधर्म प्रभव कलिः नानत्वेष्टि कलिं सम्राट सारंगैव सारभुक् कुशलान्यासु सिद्ध्यन्ति नेतराणि कृतानि यत् किं न बालेषु सूर्येण कलिना धीरभिरुण अप्रमत्त प्रमत्ते श्रियो नृषु वर्तते उपवर्णितव्येदत्वः पुण्यं पारीक्षितं जयमया वासुदेव कथो वेदम् आख्यानं यत पृच्छत या कदा भगवतः कदनीयोर्कर्मणः गुणकर्माश्रयः पुंभिः संसेव्यास्ता बुभुषुभिः ऋषिवचो सोदजेव समा सौम्य शाश्वतिर्विशदं यशः यस्तं संससि कृष्णस्य मर्त्याणाम् अमृतं हीनः कर्मन् यस्मिन् अनास्वासे धूमधूम्रात्मनां भवान् अपाय यदि गोविन्द पाद पद्मासवं वधु तुलयाम लभे नाविन्न स्वर्गं न पुनर्भवं भगवत् संख्य संगस्य मर्त्याणां किमुदाशिषः को नाम तृप्यत्र सवित् कदायं महत्तमैकान्तपरायणस्य नान्तं गुणानाम् अगुणस्य जग्मुः योगेश्वर ये भववात्ममुख्याः तन्न भवन वही भगवत प्रधान महत्तमेकांत परायणस्य हरिर्उदारं चरितं विशुद्धं शुश्रूषतं न विदनोद वित्पन्ने सवै महाभागवद परीक्षित येन भवत्काक्यम् अदप्रबुद्धिः नानन वैयासिक सप्तितेन वेजे ककेन्द्रत्वच पादमूलं तन्न परं पुण्यम् असंवृतात्तम् आख्यानम् अत्यद्भुत योगदिष्टम् आख्याहि अनन्ताचरितो बलवर्णं पारीक्षितं भागवताभिरामम् सदवाच अहो वयं जन्म प्रदो अत्यहास्म वृत्तानुपत्यापि विलोम जाताः दोष्कुल्यमादिं यदनोदि शिखर महत्तमानम् अभिधान योगः कुतः गणतो नाम तस्यः महत्तमैकान्त परायणस्य यो आनंद शक्तिर्भगवान् अनन्तः महत्गुणत्वात् यम् अनन्तमाहो एतावदालु ननु सूचितेन मुनिरसाम्यान्न अधिशायनस्य हित्यतरान् प्राप्तयतो विभूतिः यशांकुरेणं चषते अणपिप्सोः आदाविन् यत्पादनः सृष्टं जगत्विरिञ्चोपहृतार्हणाम्बः शेषं प्रणत्यन्यतमो मुकुन्तात् को नाम लोके भगवत्पदार्थः यत्र न रक्तः सहसैव धीरा व्यवोह्य देहादिषु सङ्गमूढम् वर्जन्ति तत्पारमहंस्यम् अन्त्यं यस्मिन् अहिंसोपशमः स्वधर्मः अहं हि पृष्ठाद्यमनोः भवद्भिराचक्ष आत्मापगमो अत्र यावान् नवपदन्त्यात्मसमं पदत्रेणस्तथा समं विष्णुगतिं विपश्चितः एकदानुरुत्यं व्यचरन् मृगयां वने मृगाणानुगतः शान्तः श्रुतितस्त्रुषितो पुरुषं जलाशयम् अचक्षाणः प्रविवेश तमाश्रमं तदर्शमुनिमासीनं शान्तं एडदलोचनं प्रतिरुत्यन्द्रियप्राणं मनोबुद्धिम् उपारतम् स्थानत्रयात् परं प्राप्तं ब्रह्मबोधम् अविक्रियं विप्रकीर्ण जडाचन्नं रौरवेण अजनेन च विशिष्यत् ताळुरुतगं तदा बोधमयाचत आडप्तत्र नभूं यादिः असंप्राप्ता अर्क्यसून्ततः अवज्ञातम् इवात्मानं मन्यमानश्चकोपः अबोधपूर्वः सकसः शुत्रभ्याम् अत्युतात्मनः ब्राह्मणं प्रत्यभूत् ब्रह्मणमत्सरमन्यरेव च सदु ब्रह्म ऋषेरंसे गदासुमुरकं जोषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमाहमत् एष किं निपृता शेषकरणोन्मीलितक्षणः वृषा समाधिर आहोस्वित् किं नु स्यात् शत्रुवन्तभिः तस्य पुत्र अतितेजस्वी हिरण्यबलगो अर्भुगैः राज्ञाकं प्रापितं तादं श्रुत्वा तत्रेदम् अब्रवीत् आहो अधर्मपालनं पेब्नं बलिम्बुजामिव स्वामिन्यकं यत् दासानमद्वारबाणं शृणामिव ब्राह्मणे शत्रुपन्तुर्हित्वारबालो निरूपितः सकदं तत्गृहीत्वास्तः सभाण्डं भोक्तुमर्हति कृष्णे गदे भगवतिः शास्त्रव्युत्पादकामिनां तद्भिन्न स्यात् नत्याहं सास्मि पश्यत मे बलम् एतत्परो शतां रक्षो वयसान् ऋषिबालकः कौशिक्यापि उपस्पृश्य वाक्वज्रं विससर्जः इदं लङ्घितमर्यादं दक्षक सप्तमे अहनि दंक्षति स्म कुलाङ्गारं चोदितो मे तदद्रुहं ततो आप्यत्याश्रमं बालहो गले सर्पकले वरं पितरं वीक्ष दुःखार्थः मुक्तखण्डरुरुतः सवा आङ्गिरसो ब्रह्मणक्षत्वः सुतविलापनम् उन्मील्य शनैर्नेत्रे दृष्ट्वा स्वांसे मृदोरघं विसृज्य पुत्रं पप्रच्छ वत्स कस्मात् तिरोदिशि केन वादे अपकृतम् इत्युक्तः स न्यवेदयत् ऋषम्य शब्दमादतर्कमरो नरेन्द्रं स ब्राह्मणो नात्पजम् अप्यनन्दत् अहो पतांहो महदज्ञ जय कृतम् अल्पीयसि द्रोह उरुद्धमोत्रतः नवीन्द्रवीर् नरदेवन् पराख्यं संवादम् अर्हस्यापि पक्वबुद्धेः
सम्मातमर्हसि अभिवकोपुत्ते यद्देजसा दुर्भिषकेन गुप्तः विन्तन्ति मत्रान् यहूदोपया प्रजाः अलक्ष्यमाणे नरदेव नाम्ने रथाङ्गपाणौ अयमङ्ग लोगः तदा हि चौर प्रचुरो विनक्ष्यत्य अलक्ष्यमाणो अभिवरूधवत् क्षणात् तदत्यन पापं विपैत्यनन् भयं यन्नष्टनादस्य वसुर्विलम्बकात् परस्मृति सपन्ति पृच्छते पशुस्त्रिय अर्थनपुरतस्य वो जनः तदा आर्य धर्मश्च विलीयते नृणां वर्णाश्रमाचार युतस्त्रयीमयः ततो अर्थकामापि निवेशितात्मनां स्वनाम कपिनामिव वर्णसंकरः धर्मपाणो नरपतिः सदसम्राट् बृहत्सभाः साक्षात् महाभागवत राजर्षि हयमेध यट्टे श्रुत समयदो देनो नैवास्माच्चापमर्हति अभावेशस्व प्रत्ययेषु बालेन अभक्वपुत्तिना पापं कृतं तद्भगवान् सर्वात्मा शन्तुमर्हति तिरस्कृता विप्रलप्ताः शब्दा कृषिप्ता हदापि नास्ति तत्प्रतिकुल्पन्ते तद्भक्ताः प्रभुवापि इति पुत्र कदाकेन स्वाणतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवागं तत् चिन्तयत् प्रायुष साधुवलोके परे त्वन्द्वेषि योजितः न विदन्ति न हृष्यन्ति यद आत्मा अगुणाश्रयः श्री हरे नमः शर्म नमः गोपिकार्जुनस्मरण गोविंद गोविंद अदि एकविंशत्यः सुदवाच महीवदिस्तद तत्कर्म गर्ह्यम विचिन्तयन् आत्मकृतम सुधर्मना अहो मया नीचमणाद्य मत्कृतम निराकस्य ब्रह्मणि कूढ तेजसि ध्रुवं ततो मे कृतदेव हेरणात् दुरत्ययं व्यसनं नातितिर्कात् तदस्तु कामं तव निष्कृताय मे यदा न कुर्यां पुनरेव मत्ता अत्येव राजं बलमत्त कोशं प्रकोपित ब्रह्म कुलानलो मे तहत्पत्रस्य पुनर्न मे अभूत् पापी यसित्य त्वजदेव गोप्यः स चिन्तयन्नित्यमथा शृणोतु यदा मुने सुदोक्तो निरुदिस्तक्षकाख्यः ससाधुमेने नश्रेण दक्षकान् अलं प्रसक्तस्य विरक्तिकारणम् अदो विहाये ममुच्चलोकं विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्गसेवाम् अधिमन्यमाण उभाविशत्प्रायम् अमर्त्य नित्यं या वै लसश्री तुलसी विमिश्र कृष्णाङ्गुरेणु अप्यधिकाम्बनेत्रे पुनाति लोकान् उपयत्र शेषान् हस्तं न सेवेद मरिष्यमाणः इति व्यवश्चित्य स पाण्डवेय प्रायोगपेशं प्रति विष्णुपत्यां तथ्यमुखन्ताङ्ग्रीपाणन्य भावो मुनिव्रत मुक्त समस्त संघः तत्रोपजग्मुर्भुवनं पुनान महानुभाव मुनयस्य शिष्यः प्रायेण तत्तापि क्षमापदेशः स्वयं हि तीर्थानि पुनन्ति सन्तः अतिर्वसिष्ठ श्यवणः शरत्पाण अरिष्टनेमिर्भृगुरङ्गिराश्च पराशुरगादिसुधाद राम उद्यत्य इन्द्र प्रमोद इत्मबाहु मेधदिदेवल आष्टिशेनो भारद्वजो गौतम पिप्पलादः मैत्री और्व कपश कुम्भयोनिः त्वयि वायुनो भगवन्नारदश्च अन्य च देवर्षि ब्रह्मर्षि वद्य राजर्षि वद्य अरुणादयश्च नाने ऋषिय प्रवरान्न समेदान अप्यच्च राजा सरसा भवन्ते सुगोपविष्टेष्वद देशभोजः कृत प्रणमः स्वचिकीर्षितं यत् विज्ञापयामास पविक्तचेत उपस्थितो अग्रे अविगृहीतपाणिः राजोवाच अहो वयं धन्यतमा नृपाणां महत्तम अनुग्रहणीयशीलाः राक्षां कुलं ब्राह्मणपादशौचात् दुरात्सृष्टं पद गर्ह्यकर्म तस्य मे अगस्त्य परावरेषु असक्तचित्तस्य गृहेषु अभीक्ष्णं निर्भेदमूलत्वजसावरूप यत्र प्रसक्तो भयमाश्रितत्ते तमोपयादं प्रतियन्ति विप्र गङ्गा च देवी धृतचित्तमीशे त्वजोपसृष्टकुहः तक्षको वा तत्फलं खायत विष्णुगादाः पुनश्च भूयात् भगवत्यनन्ते रतिप्रसङ्गस्य तदाश्रयेषु महोत्स्यां उभयामि सृष्टि मैत्रेस्तु सर्वत्र नमोत्विजेभ्यः पुनश्च भूयात् भगवत्यनन्ते रतिप्रसङ्गस्य तदाश्रयेषु महत्स्यां उभयामि सृष्टि मैत्रेस्तु सर्वत्र नमोत्विजेभ्यः इति स्म राजा अत्यवसायुक्तः प्राचीनमूलेषु कुशेषु तीरः उदङ्मुखो दक्षिणकूल अस्तेः समुद्रपत्न्यः स्वसुदन्यस्तभारः एवञ्च तस्मिन् नरदेवे देवे प्रायुपविष्टे दिविदेव संगाः प्रशस्य भूमौ व्यकिरण्य प्रसूनैः मुदा मुहूर्तन्तु भयश्च नेतुः महर्षयो वै समुपा कथा ये प्रशस्य सात्वित्य अनुमोदमानाः ओच प्रजानग्रहशीलसारा यदुत्तमश्लोक गुणाभिरूपम् नवा इदम राजर्षिवर्य चित्रं भवत्सु कृष्णं समनुव्रतेषु
ये अत्यासनं राजकिरीटजुष्टं सत्य जहुर्भगवत् पार्श्वकामाः सर्वे वयं तावत् इहास्महे अद्य कलेवरव्यावदसौ विहाय लोकं परं रजस्कं विशोकं यास्यत्ययं भागवत प्रतानः आशुच्य तत्श्रीगणवच परीक्षित सममुदच्युत गुरु चाभ्यलीकम् आवर्षदैनान् अविनन्त्य युक्तान् सुसृष्टमाणचरितानि विष्णुः समागता सर्पति एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहादवामुत्रच्च कश्चनात् हृदय परानुग्रहम् तदश्च वपृच्छ्यमिमं विपृच्छ हे प्रश्रप्य विप्र इति कृत्यतायाम सर्वात्मना म्रियमाणश्च कृत्यं शुद्धं च तत्रामृत शुद्धं च तत्रामृषदाभियुक्तः तत्र भगवान् व्यासपुत्रो यदृच्छया गामणमाणानपेक्षः अलक्ष्यलिङ्गनिजलापदुष्टो वृतश्च बालिरवधूतवेषः तं तु यष्टवर्षं सुकुमारपादगौरवाक्फंस कपोलगात्रम् चार्वाय यदाक्षोन् नसुतुल्यकर्ण सुब्रवाणनं कंबुसुजातगण्डं निगूढजत्रं मृदुङ्गवक्षसम् आवर्तनाभि मलिवल्कूतरं च दिगम्बरवक्त्रविकीर्णकेशं प्रलम्बबाहुं समरोत्तमापं श्यामं सदाभिच्च वयोन् अङ्कलक्ष्म्यास्तेन मनोक्तं ऋषिरस्मितेन प्रत्युत्थितास्ते मुनिः स्वासनेभ्यस्तल्लक्षणज्ञा अविगूढवर्चसम् स विष्णुराधो आदिदय आहताय तस्मै सपर्यां शिरसा आजहार तदनुवृत्तस्य बुधस्तयो अर्भगा महासने सोपविवेश पूजितः स संवृतस्तत्र महान् महीयसा ब्रह्मर्षि राजर्षि देवर्षि संगैः विरोचतालं भगवान् यतिन्तुः ग्रहक्षदारानिकरैः परितः प्रसन्तमासीनं अकुण्ठमेधसं मुनिं प्रभभागवतो अप्युपेत्य प्रणम्य मूर्त्ना वहितः कृताञ्जलिः नत्वा गिरा सुन्दरतया अन्वपृच्छत् परिषद्वाच अहो अद्य वयं ब्रह्मण सत्सेव्या शत्रुबन्धवः कृपया अतिथिरूपेण भवद्भिस्तीर्थका कृतः येषां संस्मरणात् पुंसां सत्यशुद्ध्यन्ति वैग्रहः किं पुनः दर्शनस्पर्श पादशौचासनादिभिः सान्निध्याद्य महायोगिन्य पादकानि महान्त्यभि सत्य नश्यन्ति वै पुंसां विष्णोरिव सुरेतरः अभिमे भगवान् प्रीतः कृष्णपाण्डुसुतप्रियः वैतृषसय्य प्रीत्यर्थं तद्गोत्रस्य आत्मबान्धवः अन्यदा दे अव्यक्तगतेः दर्शनं नः कथं नृणां यदरां म्रियमाणानाम संसिद्धस्य वणयसः अधपृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्यैह यत्कार्यं म्रियमाणस्य सर्वदा यच्छोदव्यम् अधो जप्यं यत्कर्तव्यं च विप्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यत्वा विपर्ययं नूनं भगवतो ब्रह्मणो गृहेषु गृहमेदिनं न लक्ष्यते हि अवस्थानम् अभिगोदोहनं क्वचित् सुदुवाच एवम् आभाषितो पृष्टः स राज्ञां श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बातरायणिः इति श्रीमद्भागवते महापुराणे वैयासिकम् अष्टादशसहस्रं परमहंस्यां संहितायां प्रथमस्कन्धे सुगागमनं नाम एकोनविंशोऽध्यायः इति प्रथमस्कन्ध समाप्तः हरिः ओं तत्सत् श्री हरये नमः श्री नमः शरण नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय मित्र ಮೊದಲ ಸರ್ಗಂ ಪೂರ್ತಿ ಮೊದಲ ಸ್ಕಂದಂ ಪೂರ್ತಿ ಆಡಿದ್ದೆ ராமாயணத்துல தான் சர்க்கம் வரும் இதுல அத்தியாயம் வரும் முதல் ஸ்கந்தம் பூர்த்தி அடையுது தடம் அடுத்தது ரெண்டாவது ஸ்கந்தம் பார்க்கணும் ராம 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 சீதாபதே ராம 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 राम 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 श्री राम नाम संकीर्तन की जय आंजनेय स्वामी की जय सर्व साधु मंडली की जय राम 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 श्रीमद् भागवत की जय राम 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 श्री हरि नमः श्री हरि नमः श्री हरि नमः।